जपदे राम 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 श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवन स्मरण गोविंद गोविंद अद षष्ठ स्कंद आराவது ஸ்கந்தம் அஜாமிலம் உபாக்கியானம் முடிஞ்சு 4வது அத்தியாயம் பாராயணம் பண்ணோம். राम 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 अद चतुर्थ अध्याय राजोवाच देवासुरनृणां सर्गो नागाणां मृगपक्षिणां सामासिकस्तया भक्तो यस्तु स्वायंभुवे अंतरे दस्यैव व्यासमिच्छामि ज्ञातुं मे भगवन् यदा अनुसर्गं यदा सत्या ससज्ज भगवान् परः सुदुवाच इति संप्रश्नमाहर्ण्य राजऋषिर्बादरायणिः प्रतिनन्द्य महायोगी जहादमुनिसत्तमाः शिशुवाच यदा प्रचेदसः पुत्रः दशरथ प्राचीनपशिषः अन्धसमुद्रात् उन्मग्नः तदृशोर्गां त्रिमैर्वृतां त्रिमेभ्यः कृत्यमाणस्ते दवोदीविदमन्यवः मुखदुहवायुमग्निं च ससृजस्तद्दिदक्षया दाप्यं निर्दह्यमाणां स्तान् उपलभ्य कुरुद्वः राजोवाच महान् गुसोमो मन्युं प्रशमयन्निव मातृभ्य महाभाग तीनेभ्य दोक्त्रमर्हत विभत्तेशवोद्योजं प्रजानां पदयस्पृतः अहो प्रजापति पतिर्भगवान् हरिरव्ययः वनस्पतिन्वोषधिश्च ससर्जोज्जमिषं विभुः अन्नं चरणमचरः ह्यवदः पादचारिणाम् अहस्तयुक्तानां त्रिपदं च चतुष्पदः योऽयं च पित्रान् वादिष्टा देवदेवेन चाणकाः प्रजासर्गाय हि कथं रक्षाणि निर्दक्तुमर्हते आदिष्टद सदम् अर्कं गोपं यच्छद दीविदं पित्रा पितामहेनाभि दुष्टं प्रपितामहे हि तोगानां पितरौ ब्रन्तु दृश पक्ष्मस्त्रियापदिः पदिं प्रजानां भिक्षूणां गृह्यज्ञानां मुदस्पसुहृत् अन्तर्देहेषु भूतानाम् आत्मा आस्ते हरिरीश्वरः सर्वं तद्दृष्ट्यमीक्षत्वम् एवं वस्तोषितो ह्यसौ समुत्पदितं देहम् आकाशान् मन्युमुल्पणम् आत्मजिज्ञासया यच्चेत् स गुणान् अधिवर्तते अलं दक्ते द्रुमैर्दीनैः द्रुमैर्दीनैः किलानां शिवमस्तुवः वा श्रीं यशा वरा कन्या पत्नीत्व प्रतिगृह्यताम् इत्यामन्द्रियवरारोहां कन्याम् अप्सरसीं नृप सोमो राजा ययौ तत्वा दे धर्मेणो उभये मिरे देभ्यस्तद्दस्यां समभवत् दक्षः प्राचेदस किल यस्यः प्रजा विसर्केन लोह आपुरिदास्त्रयः यदा ससज्जबोधानि दक्षो दुहितृवत्सलः रेतसा मनसा चैव तन्ममा वहित शृणु मनस्य वासुजत् पूर्वं प्रजापतिरिमा प्रजाः देवासुरमनुष्यादीन् नभस्थलजलौकसः तमब्रह्मिदमालोक्य प्रजासर्गं प्रजापतिः विन्त्यापादान् उपव्रज्य स्व आचरत् दुष्करं तपः तत्र आगमर्षणं नाम तीर्थं पापहरं परम उपस्पृश्यानुसवणं नवसा अदोषयत् हरिम् अस्तोषित् अंसगुह्येन भगवन्तमदोक्षजमं दुप्यं तत् अभिदास्यामि हस्या दुष्यत् यदो हरिः प्रजापतिरुवाच नमः पराय अविदिता अनुभूतये गुणत्रयाभास निमित्तवन्तवे अदृष्टदाम्ने गुणतत्त्वबुद्धिभिः निवृत्तमानाय तदेत् स्वयंभुवे न यस्य सख्यं पुरुषो अवैधी सख्युः सगा वसन् संवसतः पुरे अस्मिन् गुणो यदा गुणो व्यक्तदृष्टेः तस्मै महेशाय नमस्करोमि देहे असव अक्षा मनोबोधमात्रा नात्मानमन्यमञ्च विदुं परं यत् सर्वं भुवान् वेद गुणं शतज्ञो न वेद सर्वज्ञम् अनन्तमीडे यदो रामो मनसो नाम रूपस्य दुष्टस्मृति संप्रमोषात् ये केवलया सुसंस्थया हंसाय तस्मै शुचिसत्मने नमः मनीषिणो अन्तर्हृदिः सन्निवेशितं स्वशक्तिर्नभविष्ट वृस्त्रिविद्भिः मक्ष्णीं यदा तारुणि पाञ्चदश्यं मनीषया निष्कर्षन्ति गूढं स वै ममाशेष विशेषमाया निषेध निर्वाण सुखानुभूतिः स सर्वनाम स च विश्वरूपः प्रसीदताम् अनिरुक्तात्मशक्तिः यत्यनिरुक्तं वचसा निरूपितं
दियाक्षविर्वा मनसा बोधयस्य मा भूतस्वरूपं गुणरूपं हि तत्तत् स वै गुणाभाय विसर्गलक्षणः विसर्गलक्षणः यस्मिन् यदो येन च यस्य यस्मै यद्यो यदा मूलदे खाद्यते च परावरेशं परमं प्राक् प्रसिद्धं तत् ब्रह्म तथेदुर अनन्यतेकं यत्शक्तयो वदतं वादिनां वै विवाद संवाद भवो भवन्ति कुर्वन्ति चैषा मोहरात्म मोहम तस्मै नमो अनंत गुणाय भूम्ने अस्ति नास्ति च वस्तुनिष्ठयोर एकस्तयोर्भिन्न विरुद्धम धर्मयोः अवेक्षितं किंचन योग सांख्ययोः समं परम क्षणगोलम बृहत्तत् यो अनुग्रहात्तं भजतं पादमूलम अनाम रूपो भगवान् अनन्तः नामानि रूपाणि च जन्मकर्मभिः पेचे मह्यं परम प्रसीदतु य प्राकृत ज्ञान पदे जनानम यदा शयं देह गदो विवादी यदा निलपाति ममाश्रितो गुणम से ईश्वर में गुरुदान मनोरथम श्री सुगोवाच इदिस्तुत संस्तुवतः स तस्मिन् आगमर्षणे आविरासित गुरुश्रेष्ठ भगवान भक्तवत्सलः कृतपाद सुवर्णांसे प्रलंबाष्ट महाभुजः चक्र संकासी चर्मेशु धनुपाश गदाधरः पीतवास घनश्यामः प्रसन्न वदनेक्षणः वनमाला निबीतांगो दशश्री वत्सकौस्तुभः महागिरीट खड़ग स्फुरन् मकरकुण्डलः काञ्चाङ्गुलीय वलय नूपुर अंगदभूषितः त्रैलोक्य मोहनं रूपं बिप्रद्रि भुवनेश्वरः रुद्र नारद नन्दात्यः पार्षदिः स्वरयोधभिः स्तूयमानो अनुगायद्भिः सिद्धगन्धर्वचारणैः रूपं तन्महदाश्चर्यं विचक्ष्याघत सात्वसः अनामदण्डवत् महद् हृष्टात्मा प्रजापतिः न किंचनोदीरयद् इदुम् असगत् त्रिव्रया मुदा आवरितं मनोद्वारैः क्षदिन्य इव निर्जरैः तं तदा वदतमर्दं भक्तं प्रजागामं प्रजापतिं सिद्धक्ष्णः सर्वभूतानां इदमाह जनार्दनः श्रीभगवानुवाच प्राचेतस महाभाग संस्थितिस्तवसा भवान् यत्सत्यया मत्परया मयि भावं परं गतः प्रेदोऽहं ते व्रजानाथ यद्दे अस्योद्ब्रह्मणं तपः ममेश कामभूतानां यत् भूयासुर्विभूतयः ब्रह्मा भवो भवन्तश्च मनवो विबुधेश्वरः विबुधयो मयमवक्ष्येद बोधानं बोधिहेदवः तपो मे हृदयं ब्रह्मस्त तनुर्विद्या क्रिया आकृतिः अङ्गानि क्रतवो जाता धर्म आत्मा सवत्सुराः अहम् एवासम् एवाग्रहे नान्यत् किञ्चान्तरं बहिः संख्यानमात्रमव्यक्तं प्रसुप्तमिव विश्वतः मयि अनन्तगुणे अनन्ते गुणदो गुणविग्रहः यदा आसीत् तदा एव अत्यः स्वयंभुः समुत्ततजाज्यः स वै यथा महादेव मम वीर्योपब्रह्मितः मेने किलम् इवात्मानम् उद्यतः सर्वकर्मणि अदमे अभिहितो वेदेवस्तवो अदप्यद तारणम नव विश्वसुजो गुरुष्मान् येनादौ असृजत् विभुः येष पञ्चजनस्याङ्ग दुहिता वै प्रजापतिः असिक्ति नाम पत्नीत्वे प्रजेश प्रतिगृह्यताम् विद्रव्यवाय धर्मस्त्वं प्रजासर्गमिमं पुनः विद्रव्यवाय धर्मिण्यां भूरिशो भावयिष्यसि तत् अधस्तात् प्रजाः सर्वा विदुनीभूय मायया मदीयया भविष्यन्ति हरिष्यन्ति च मे बलिं मे शिशुवाच इत्युक्त्वा मिषदस्तस्य भगवान् विश्वपावनः स्वप्नोपलब्धार्थ इव तत्रैव अन्तर्तते हरिः इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां षष्ठस्कन्धे चतुर्थाध्यायः श्री हरे नमः शरण शरण नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द जय जानिकान्त स्मरण जय जय राम राम। अथ पंचमाध्यायः आंजनेय स्वामी की जय। अथ पंचमाध्यायः श्री सुगवाच तस्यां च पांचजन्यां वै विष्णुमायोपप्रमितः हरिहस्ता संज्ञानायुधं पुत्रान् अजनयत् विभुः अप्रधर्मशीलस्त्वं जलस्ते शैलस्ते सर्वे दाक्षायण नव पित्रा प्रोक्ता प्रजा सख्ये प्रदेशं प्रयुगदशम तत्र नारायण सरस्ते सिंधु समुद्रयोः संगमो यत्र सुमहन् मुनिसिद्ध निषेविदम् तत्त्वस्पर्शनादेव विनिर्तोदमलाशयः धर्मं पारमांस्यं च प्रोत्पन्नं मदयो अवाप्युत देववेदव ये वक्रं पित्रादेशेन यन्त्रितः प्रजा विवृत्तये यत्तान् देवर्षिस्तान् तदर्शः उवाच चादहर्यस्वः कथं शक्ष्यते वै प्रजाः आतृष्वान्तं भुवो यूयं बालिसा बदबालकाः तदैक पुरुषं राष्ट्रं बिलश्च आतुष्टनिर्गमं बहुरूपं स्त्रियं चापि पुमांसं पुंसलीपदिं नदीम् उपयतो वाहां पञ्चपञ्चात्पुदं गृहं क्वचित् दंसं चित्र कथं सौरभव्यं स्वयं प्रभ्रमिं कथं स्वपितरादेशाम् अविद्वांसो विपश्चितः अनुरूपम् अभिज्ञाय अहो सर्गं करिष्यते
श्रीशुकोवाच तन्निशं याद हर्यस्वः औत्पत्तिकं मनीषया वाचगुणं तु देवर्षे स्वयं विमुमृषुर्तिया भोक्षेत्रं देवसंख्यं यत्तानादि निजपन्तनम् आतुष्वा तस्य निर्वाणं किम् असत्कर्मभिर्भवेत् यज्ञ एवेश्वरस्वर्यो भगवान् आश्वाश्रय परः तम् अतुष्वा पुंसः किम् असत्कर्मभिर्भवेत् पुमान् नैवेदी यद्गत्पः बलस्वर्गं गतो यदा प्रत्यक्तामाभितः यः किम् असत्कर्मभिर्भवेत् नानारोगा आत्मनो बुद्धिः स्वैरिणीव गुणान्विता तन्निष्ठं महतस्येह किम् असत्कर्मभिर्भवेत् तत्सङ्गभ्रंशितैश्वर्यं संसरन्तं घुवार्यवत् तत्गतिरबुधस्येह किम् असत्कर्मभिर्भवेत् ययगरिं शिष्यप्ययगरिं मायां वेलाहुलान्त वेगितां तस्य तमभिज्ञस्य किम् असत्कर्मभिर्भवेत् पञ्चविंशतितत्त्वानां पुरुषो अद्भुतदर्पणम् अध्यात्मम् अबुधस्येह किम् असत्कर्मभिर्भवेत् ऐश्वरं शास्त्रमुत्सृज्यः बन्धमोक्षानुदर्शनं विविक्तपदमज्ञाय किम् असत्कर्मभिर्भवेत् कालचक्रं भ्रमिस्तीक्ष्णं सर्वनिष्कर्ष यज्जगत् स्वतन्त्रम् अबुधस्येह किम् असत्कर्मभिर्भवेत् सहस्रस्य पितरादेशं यो न वेद निवर्तकं कथं तदनुरूपायः गुणविश्रम्यो उपक्रमेत् यदि व्यवसिता राजन् हर्यस्व एकचेतसः प्रयुस्तम परिक्रम्य पन्ताणम् अनिवर्तनम् स्वरब्रह्मणि निर्बाध ऋषिकेश पदाम्बुजे अखण्डं चित्तमावेश्य लोकान् अनुचरन् मुनिः आसं निसंज्य पुत्रान् नारदाक्षीरसासारि नाम अन्वदप्यदकशोचन् सुप्रजस्त्वं शुचं पदं स भूयः पञ्चजन्यायाम् अजयेन परिसान्त्वितः पुत्रान् अजनयत् दक्षः सबलस्वान् सहर्षः देवैः पित्रा समादिष्टः प्रजा सर्गे तदव्रताः नारायण सरो जग्मुर्यत्र सिद्धः स्वपूर्वजः तत्तुपस्पर्शनादेव विनुत्तमलाशयः जपन्तो ब्रह्म परमं देवस्ते अत्र महत्तपः अभक्ष कदिचिन्मासान् कदिचित् वायुभोजनः आराधयन् मन्त्रमिमम् अप्यस्यन्त हिरस्पतिम् ओं नमो नारायणाय पुरुषाय महात्मने विशुद्ध सत्वदिष्ण्याय महाहंसाय धीमहि इति तान् अभि राजेन्द्रपदे सर्गधियो मुनिः विवेद्य नारद प्राह वाचकूडानि पर्ववत् दाक्षायण संसृणुत कदतो निर्निगमं मम अन्विच्छदानुपदवीं प्रातॄणां प्रातृवत्सलः प्रातॄणां प्रागिनं प्रादाव्यो अनुतिष्ठति धर्मवित् स पुण्यवन्तो पुरुषो मरुद्भिः सह गोमोदते एतावत् उक्त्वा प्रयो नारदो अमोघदर्शनः देवैः चान्वगमन् मार्गं भ्रातॄणां येव मारिष सत्रेचीनं प्रदेचीनं परस्य अनुपदं कतः नात्यविदे निवर्तन्ते पश्चिमा यामिनीरिव बहुन् पश्यन् प्रजापतिः पूर्ववन्न नारदकृतं पुत्रनाशमुपाशृणोत् चुक्रोधः नारदायासु पुत्र शोक विमूर्छितः देवर्षिमुपलप्याः रोषात्स्फुरितातरः दक्षोवाच अहो असाधो साधूनाम साधुलिङ्केन नस्त्वया असत्त्वकार्यार्भकाणां भिक्षोर्मार्ग प्रतिष्ठितः तैलस्त्रिभिरमुक्तानाम् अमीमांसितकर्मणां इत्यादः शेष पावलोहयोरुभयो कृतः एवं तन्निरणक्रोशो बालानां मदिविद्धरेः ऋणैस्त्रिभिरमुक्तानाम् अमीमांसितकर्मणां इत्यादः शेष पावलोहयोरुभयो कृतः एवं तन्निरणक्रोशो बालानां मदिविद्धरेः पार्षदमध्ये चरसि यशोः निरपत्रपः अनुबाहपदा नित्यं बोधा अनुग्रह कादराः हृदय त्वम सौहृदक्ष्णमन् बहिरङ्गरम् अवैरिणां नेत्रपुंसं विरागः स्यात्वयः केवलिनां वृषा मन्यसे यत्युपशमः स्नेहपाशनिकृन्तनं नानुभूय न जानादिः पुमान् विषयदीक्ष्णतां निर्विद्येत स्वयं दस्मन्न तदा भिन्नतिः परैः यन्नस्त्वं कर्मसन्तानं साधनं गृहमेदिनां कृतवानसि दुर्मर्शं विप्रियं दवपामर्षितं तन्द्रकृन्तन यन्नस्त्वम् अभद्रम आचर पुनः तस्माल्लोकेशे ते मूढ न भवेत् भ्रमतः शिशुवाच प्रतिचक्राः तद्बाढं नारदः साधुसम्मतः एतावन् साधुवादो हि तितिक्षेदेश्वरः स्वयं श्रीहरे नमः शरणः गोपिकार्जुन स्मरणं गोविन्द गोविन्द 68 श्रीशुवाच ततः प्राचेदसो
आसिक्याम अनुनीतः स्वयंभुव षष्ठीं संजनयाम असदहित्रुः पुत्रवत्सलः अशधर्माय कार्ये कायन्तो त्रिषट् त्रिनव दत्तवान् बोधांगिर कृशास्पेभ्यो ते दाक्ष्याय चावरः नामधेयान् यमोषं त्वं सावत्यानं च मे शृणु यासमं प्रसूति प्रसवेर्लोक आवृतास्त्रयः बाणुर्लम्बा खगुब्जामिर् विश्व सात्य मरुत्वति वसुर्मुहूर्ता संकल्प धर्मपत्न्यः सुधान्न शृणु बाणस्तुरेव ऋषभः इन्द्रसेनस्तदो नृपः विद्योत आसिल लम्बायस्तदश्च स्तनयत्नवः खगुभः सङ्गडस्तस्य केकरस्तनयो यतः भुवो दुर्गाणि जामेयः स्वर्गो नन्दिस्तदो अपवत् विश्वे देवास्तु विश्वायः प्रजांस्तान् प्रचक्षते सात्यो गणस्तु स्वाध्यायः अर्थसिद्धिस्तु तत्सतः मरुत्वंश्च जयन्तश्च मरुत्वत्यं बभूवधुः जयन्त वासुदेवंश ववेन्द्र इदियं विदुः मुहूर्तिका देवगणा मुहूर्तायाश्च चक्निरे ये वै फलं प्रयच्छन्ति बोधानम स्वस्वकालवचम् संकल्पयाश्च संकल्पः काम संकल्पज स्पृहः वसवाष्टो वसवभूस्तास्तेषां नामानि मे शृणु द्रोण प्राणो ध्रुव अर्क अग्निर्दोषो वसुर्विभावसुः द्रोणस्य अभिमतेः पत्न्यः अश्वशोकपयातयः प्राणस्योज्जस्पति भार्या सह आयुः प्रोरोजवः ध्रुवस्य भार्या धरणी सूत विविधा पुरः अर्घस्य वासना भार्यः मुत्रस्तर्शादय स्मृतः अग्निर्भार्या वसोर्धारा पुत्र द्रविणखातयः स्कन्दस्य कृत्तिका पुत्र ये विशाखादयस्ततः दोषस्य सर्वरी पुत्रः शिशुमारो हरे कला वसुरांगिरसी पुत्रः विश्वकर्मा कृतिपतिः कदो मनुश्चाक्षुषो अभूत् विश्वे सात्यमनो सुतः विवा वसुर असुदोषः व्यष्टं रोचिषमातपं वञ्चयामादभूतानि हि येन जागृति कर्मसु स्वरूपासोदबोधस्य पार्यारुत्रांश्च कोडिशः रैवद अजो भवो विमः वाम वुक्रो वृषागभिः बुन्त्यो बहुरूपो महानिधि रुद्रस्य पार्षदाश्चान्ये घोरबोध विनायकः प्रजापतिरङ्गिरसः स्पदा पत्तिपितृनर अधर्वाङ्गिरसम वेदम पुत्रत्वे चागुरुत् सदी कृशास्वाचिषि भार्यायाम धूम्रकेशम अजिजनत् दिशनायाम वेदशिरोः देवलं वयनं मनुम दाक्षस्य विनदः कत्रुः पदङ्कियामिनीति च पदङ्क्यसूद पदखानयामिनी सलबाणत् सुवर्णासूद करणं साक्षात् यज्ञेश वाहनं सूर्यसूद मनोरम च वर्तुरनाहन् अनेकशः कृत्तिकादीनि नक्षत्राणिन्तो पत्न्यस्तु वारदः दक्षसावत् सो अणवत्यस्तासु यक्ष्मगृहात्तितः पुनः प्रसत्यतं सोमकला रेवे क्षये स्थिताः शृणुनामानि लोकानां मातॄणां शङ्कराणि च अधः कश्यप पत्नीनां यत्प्रसूतमिदं जगत् अदितिर्तनु गाष्टा अरिष्टा सरसा इराः मुनिः क्रोधपसा ताम्र सुरभि सरमा तिमिः तिमिर्यादो गणा आसन्न स्वापदा सरमा सुताः सुरभिर्महिषा गावो ये छान्ये त्रिशपा नृप त्रिशपा नृप ताम्राय श्येन कृत्रात्या शरगत्रात्या मुनिरप्सरसां गणः तन्दशोकादयः सर्वराजन् क्रोधवशात्मजः इलाय भूरुहा सर्वे याददानाश्च सौरसः अरिष्टायाश्च गन्धर्वः काष्ठायः ते शवेदराः सुधा धनुर् एकषष्टिस्तेषां प्रातानिकान् शृणु ते मत संवरारिष्टः हयग्रीव विभावसः अयोमुखः शङ्कुशिरा सर्वाणुः कपिलारुणः पुलमा वृषपर्वच एकचक्रो अनुतापनः धूम्रकेश विरूपाक्ष विप्रचित्तिश्च दुर्जयः सर्वाणो सुप्रभां कन्याम् उवाह दमचिकिल वृषपर्वणस्तु संविष्टः यद्नाहुषो बलि वैश्वानरः सुधा यास्तः सदस्रश्चारुदर्शनः उपदानवि हयशिरः पुलोमः कालकाय तदा उपदानवि हिरण्याक्षः कर्तुर्हयशिरं नृपपुलोमं कालकं च त्वे वैश्वानरः सुधे दुःखः ये मे अधः भगवान् कश्यप ब्रह्मचोदितः पौलोमा कालके यश्च दानवः युद्धशालिनः दयो षष्टिसहस्राणि यज्ञक्नांस्ते पितुपिता जखान स्वर्गदो राजन् एक इन्द्र प्रियङ्करः
विप्रसिद्धि सिंहिकायम सदम चैकम अचिचनत् राहुच्यष्टम खेद सदम ग्रहत्वं च उपागतः आदादस्व यदं वंशो यो आदितेर अनुपूर्वशः यत्र नारायणो देवः स्वांसेन अपतरत् विभो विवस्वन अद्यमा भूषः त्वष्टाद सविता भगः दादा विदादा वरुणः मित्र शक्र उरुक्रमः विवस्वतः शातदेवं संज्ञासूयते वै मनुम मिथुनं च महाभागा यमं देवं यमिं तदा सैव भूत्वाद वडवः नासत्यौ सशुभे पुवि छाया शनिश्चरं लेभे सावर्णिं च मनुं ततः अन्यं च दवदिम या वै भवरे संवरणं पदिम अर्जं नः मातृका पत्नी रयोश्चर्षणयः सुतः यत्र विमहर्षि जात ब्रह्मणाच्चोपकल्पिताः भूषणाबद्य पिष्टादो भक्तदन्तापवत् पुरः यो असव दक्षाय कुविदम जहास विवरदत्तजः कष्टदैत्यानुजा भार्या रचना नाम कन्यका सन्निवेशस्तयोर्जज्ञे विश्वरूपश्च वीर्यवान् तं बभ्रेश्वरगणः स्पृश्रियं ते सदामपि विमदेन परित्यक्ता गुरुणा आंगिरसेन यत् श्रीहरि नमः शर्म गोविगार्जुनस्मरणं गोविंद गोविंद अध सप्तमोऽध्यायः राजोवाच कस्य हेतो परित्यक्ता आचार्येण आत्मनः सुराः एतदाचक्ष्व भगवान् शिष्याणामक्रमं गुरौ श्रीशुगोवाच इंद्रस्त्री भुवनैश्वर्य मधुर्लंघित सत्पथः रुद्रैः आदित्यैर्नृप विश्वे देवश्च सात्यश्च नासत्याप्यां परिषदः सत्यचारण गन्धर्वैर्मणिभिर्ब्रह्मवादिभिः विद्याधराप्सुरभिश्च किन्नरैः पदकोरकैः निषेव्यमाणो भगवान् स्तूयमानश्च भारतः उपगीयमाणो ललितम् आस्थानात्यासनाश्रितः पाण्डुरेण आदपत्रेण चन्द्रमण्डलचारणः युक्तश्चान्यः पारमेश्च अमरव्यसनादिभिः विराजमान पौलम्यः सह धर्मासनया वृषम स यदा परमाचार्यं देवानामात्मनश्च नाप्यनं तद संप्राप्तं प्रत्युद्धान आसनादिभिः वाचस्पतिं गुनिवरम सुरासुर नमस्कृतम नो चाचल आसनादिन्द्रः पश्यन्नपि सभागतम पदो निर्गत्य सहसा कविरांगिरस प्रभुः आयु स्वगृहं दुष्टं विद्वान् श्रीमद विक्रियाम दर्ह्य प्रतिबुद्ध्येन्द्रो गुरुहेरणमात्मनः गर्हयामास सदसे स्वयं आत्मानमात्मना अहो पद ममा साधु कृतं बहि दप्रबुद्धिना जन यन्मयैश्वर्यमत्तेन गुरु सदसि कात्कृतः को गुरुत्येद पंडितो लक्ष्मीं त्रिविष्टव पदेरपि ययाहम् आसुरं भावं निधो अत्य विपुदेश्वरः ये पारमेष्ठ्यम दशनम् अधितिष्ठन् न कञ्चनः प्रत्युदिष्ठेति ब्रूयधर्मं तेन परं विदुः देशं कुपदेष्ट्रूणां पदतं तमसिह्यतः यश तद्योर्वचस्ते वै मज्जन्त्यास्मप्लवा इव अदाहुम् अमराचार्यम् अहाददिशनं तुजम् प्रसादयिष्यः शिष्णतच्चरणं स्पृशन् एवं चिन्तयदस्तस्य महोनः भगवान् गृहात् बृहस्पतिर्गतो अदृष्टां गतिमत्यात्ममायया गुरोर्नादिकतः संज्ञां परीक्षन् भगवान् स्वराट्ध्यायनिधिया सुरयुक्तः सर्वनालपदात्मनः तत्श्रद्धैव असुरः सर्वे आशित्यवसनसमस्मदं देवान् प्रत्युद्यमं चक्रुर्दुर्मतो आदतायनः दैर्विशिष्टेषुभिः दीक्ष्णे निर्भिन्नाङ्गो गुरुबाहवः ब्रह्माणं शरणं जग्मुः सखेन्द्रा नतकन्तराः तांस्तताप्यर्थितान् वीक्ष भगवानात्मभूरजः कृपया परया देव्य उवाच परिसान्तयन् ब्रह्मोवाच अहो बद स्वरश्रेष्ठ ह्यभद्रं वक्रतं महद् ब्रह्मिष्टं ब्राह्मणं तन्दम् ऐश्वर्यान्नाप्यानं तद् दास्यायम् अनयस्यासित् परेभ्यः परापपः प्रेक्षिणेभ्यः स्ववैरिभ्यः संवृत्तानं च यत्सुरः भगवन् प्रसद पश्य प्रक्षिणान् गुरुपदिक्रमात् सम्प्रत्युपचितान् भूयः काव्यमारात्य भक्तितः आदिधीरन् दलयन ममाभिभृगदेवतः त्रिविष्टवम् किं गणयन्त्यपेत्य मन्त्र भृगुनाम अनुशिक्षितार्थः न विप्रगोविन्द गभीश्वराणम् भवन्त्यभत्राणि हरेश्वरणं तत् विश्वरूपं भजदासु विप्रं तपस्विनं त्वाष्टमदात्मवदन्तं
त्वाष्ट्रमतात्मवन्तं सभाजितात्तन स विशास्यते भोः यदि क्षमिष्यत्वम् उदास्य कर्म समिष्यत्वम् उदासी कर्म शिशुगोच स एवं उदिता राजन ब्रह्मणा विगतच्वरः ऋषिमत्वाष्टमुपव्रज परिष्वच्चेतमब्रुवन् देववचो वयं ते अदितयः प्राप्ता आश्रमं भद्रमस्तु ते काम संपाद्यतां तातः पितॄणां समयोचितः पुत्राणां हि परो धर्मः पितृशुश्रूषणं सदा अभिपुत्रवदं ब्रह्मणे किमुदः ब्रह्मचारिणम् आचार्यो ब्रह्मणो मूर्तिः पिता मूर्ति प्रजापतिः भ्राता मरुत्पदेर्मूर्तिर्माता साक्षात् शिदेस्तनुः तया भगिनीमा मूर्तिर्धर्मस्यात्मादि अदितिः स्वयं अग्निरप्याकदो मूर्तिः सर्वभूतानि चात्मनः तस्मात् पितॄणाम् आर्ताणाम् आर्तिं परपराभवम् दवसा वणिगस्ताद संदेशम कर्तुमर्हसि वृणीमहे त्वा तु उपाध्यायं ब्रह्मेष्टं ब्राह्मणं गुरुम यदाञ्जसा विजयश्यामः सपत्नंस्तव तेजसा न गर्हयन्ति ह्यर्थेषु यविष्टाङ्ग्री अभिवादनं छन्देभ्यन्यत्र न छन्दोप्यन्यत्र वै छन्दोप्यो अन्यत्र न ब्रह्मण वयो ज्येष्ठस्य कारणं ऋषिर्वाच अप्यत्यदस्रगणैः पौरोहित्ये महातपः स विश्वरूपस्थानाः प्रसन्नश्लक्ष्णया गिरा विश्वरूपवाच विगर्हितं धर्मशीलैः ब्रह्मवच्च उपव्ययं कथं नो मत्वितो नाथः लोकेशर अभियाचितं प्रत्याख्यास्यदि तस्यः स एव स्वार्थ उच्यते अकिञ्चनानां हि धनं सुलोचनं देनः निर्वृत्तिद साधु सत्क्रियः कथं विगह्यन् करोमि यदीश्वराः पौरोदशं हर्ष्यति येन दुर्मतिः तदा भिन्न प्रतिब्रूयां गुरुभिः प्रार्थितं कियत् भवतां प्रार्थितं सर्वं प्राणिरत्यश्च साधये श्रीशुकोवाच देव्य एवं प्रतिश्रुत्य विश्वरूप महातपः पौरोहित्यमृतचक्रे परमेण समाधिना सुरत्विषं श्रियं गुप्तम् औसनस्याभिविद्ययाम् आचित्यादान् महेन्द्राय वैष्णव्या विद्यया विभो यया गुप्त सहस्राक्षो दिज्जिक्य असुरचमुर्विभुः तां प्राहस महेन्द्राय विश्वरूप उदारधिः श्रीहरे नमः शरण शरे नमः गोपिका जीवनस्मरण गोविंद गोविंद अथ अष्टमोऽध्यायः राजोवाच यया गुप्त सहस्राक्ष सभाहान् रिपुसैनिकान् क्रीडन्निव विजित्य त्रैलोक्या पुपुजे श्रियं भगवंस्तन्न ममाख्याहि वर्म नारायणात्मकम् यदा आददायेन शत्रुन येन गुप्त अजयन् मृते शिशुगोवाच मृतः पुरोहितस्त्वाष्ट्रो महेन्द्राय अनुपृच्छते नारायणाख्यं वर्मः तदिहैकमनाशृणु विश्वरूपवाच दौदाङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरण्यासो मन्त्राप्यम वाक्यद शुचिः नारायणमयं वर्म सन्नह्येत् भव आहदे पादयोर्जानुनो ऊरुर्वोदरे हृत्योदरसि मुखे शिरस्य अनुभूर्य ओंकारादीनि विन्यसेत् ओं नमो नारायणायेति विपर्ययम् अदाविव करन्यासं ततः कुर्यात् द्वादशाक्षर विद्यया प्रणवादि यहारान्तम् अंगुल्य अंगुष्ठपर्वसु न्यसेत् तृतीय ओंकारम विकारमणुमूर्तनि शकारं तु ब्रुवर्मध्य नकारम शिखया दिशेत् वेकारं नेत्रयो युञ्चन् नकारं सर्वसन्तिषु महारं मन्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेत् बुधः सविसर्गं पठन्तं तत् सर्वदिक्षु विनिर्दिशेत् ओं विष्णवे नमः इति आत्मानं परमं ध्यायेत् इत्ययं शक्तिवीर्युधं विद्याजयस्तवो मूर्तिम् इवं मन्त्रमुदाहरेत् ओम हरिर्विदित्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदकेन्द्रपृष्ठे तरारि चर्मासि गदेषु चाव पाशान् तदा अनु अष्टगुण अष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यं वर्णस्य पाशात् स्थलेषु माया वडुवामणाव्यात् त्रिविक्रमस्के अवधु विश्वरूपः दुर्गेष्वडव्याजी मुखादिषु प्रभुः वायान् नृसिंहो असुरयोधवारिः विमुञ्चदोग्यस्य महाट्टहासं दिशो विनेतुन्यपतंश्च गर्भः रक्षत्वसो मात्वनि यज्ञकल्पः स्वदंश्रयोन्नीतधरो स्वदंश्रयोन्नीतधरो वराहः राम त्रिकूटेश्वर विप्रवासे लक्ष्मणाव्यात् भरताकृज अस्मान् मामुक्रधर्मात् अखिलात् प्रमादान् नारायण पादु नरश्च हासात् तस्तस्त्वयोगादद
तत्तस्तयोहादद योगनाथः पायात गुणेश कपिल कर्म बंधात् सनत कुमार अवध कामदेव थयशेष मां पदि देवहरणात् देवर्षिवर्जः पुरुषाचंद्रात् कूर्म हरिमं नरयात शेषात् धन्वंतरि भगवान पार्थपत्यात् त्वन्द्वात् भयात् ऋषभ निर्जितात्मा यक्षस्य लोकात् जनान्तात् बलो गणात् क्रोधवशात् अहीन्द्रः तैवायन भगवान प्रबोधात् बुद्धस्त पाखंड गणात् प्रमादात् कल्गी कले कालमलात् प्रभातु धर्मावनायोर कृदावतारः मम केशव गदया प्राद्रव्यात् गोविंद असंगमात्वेनुः नारायण प्राक्ष्ण उदात्त शक्तिर्मध्यं दिने विष्णुरदीन्द्रवाणिः देव अवरक्ष्णे मधुहोकृतन्वा सायं त्रिधामा अवधु माधवो मां दोषे ऋषिकेश उदात्तरात्रे निषेधयेक अवधपत्मनाभः श्रीवत्सदामा वररात्र ईशः प्रत्युष ईशो आशिधरो जनार्दनः दामोदर अव्यात्त अनुसन्त्यं प्रभाते विश्वेश्वर भगवान् कालमूर्तिः चक्रं युगन्ताणल दिक्मनेमि ब्रह्मन् समन्तात् भगवत् प्रयुक्तम् तन्दक्ति अधिसैन्यमासु कक्षं यदा पादसखो खुदाशः गदे असनिस्पर्शन विस्फुलिङ्गे निष्पिण्डि अजित प्रियासि पुष्पांड वैनायक यक्ष रक्षो भूतग्रहं चूर्णयारिण्य त्वं याददान प्रमदं प्रेद मातृ पिशाच विप्रग्रह घोर दृष्टिन् करेन्द्र वित्र वय कृष्णपूरितो भीमस्वनो हरिर्हृदयानि कंबयन् त्वं दिक्मदारासि वरारि सैन्यं ईश प्रयुक्त मम चिन्ति चक्षुंसि चर्मच्छतचन्द्र आच्छादय त्रिषां अहोणं हर पापचक्षुषां एन्नो भयं ग्रहेभ्य अभूत् केदुभ्य नृभ्य एव च सरिसृभ्य दंशिभ्य भूतेभ्य अहोप्य एव वा सर्वान् वेदानि भगवन् नाम रूप हस्तकीर्तनात् प्रयान्त संशयं सत्य येन श्रेय प्रदीपकः गरुड भगवान् स्तोत्रस्तोभश्चन्दोमय प्रभुः रक्षत्व शेषकृत्यभ्यः विश्वक्सेन स्मनामभिः सर्वावत्यो हरेर्नाम रूपायान आयुधानि नः बुद्धिन्द्रिय मन प्राणन पान्तु पार्षदभूषणाः यदा हि भगवान् एव वस्तुतः सदसश्च यत् सत्येन अनेन न सर्वे यान्तु नाशमुपद्रवः यदैकात्म्यानुभावानां विकल्परहित स्वयं भूषणायुधं लिङ्गाख्या दत्ते शक्ति स्वमायया तेनैव सत्यमानः सर्वज्ञ भगवान् हरिः पाद सर्वैः स्वरूपेणः सदा सर्वत्र सर्वगः विदिक्षु दिक्षुत्वमदं समन्तात् आन्ध्रबहिर्भगवान् नारसिंहः प्रहाभयं लोकभयं स्वनेन स्वदेजसा प्रगस्त समस्तदेशः भगवन्निदमाख्यादम वर्मः नारायणात्मकं विजयस्यञ्चसा येन दंशितो असुरयूथपान् एतद्धारयमाणस्तुः यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्य सात्वसात् स विमुच्यते स गोदशित् भयं तस्य विद्यं धारयतो भवेत् राजदस्युग्रहादिप्यो व्याघ्रादिप्यश्च कर्किचित् यमां विद्यां पुरा कश्चित् कौशिको धारयन्त्वजः यो हतारणया स्वाङ्गं जहोस मरुदन्वने तस्योपरि विमानेन गन्धर्वपदिरेखता ययो चित्रदः स्त्रीभिर्बुधो यत्र त्वजक्षयः अखणानन्यपदत्त सत्य स विमानहो ह्यवाक्षराः स बालहिल्य वचनात् अस्तिन्यादाय स्मृतः प्राच्य प्राची सरस्वत्यं स्नात्वा दामस्वमन्वगात् श्रीशुवाच य इदं शृणुयात् काले यो धारयति छात्रतः तं नमस्यन्ति भूतानिः मुच्यन्ते सर्वतोपयात् एतां विद्याम् अधिगतः विश्वरूप शतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजः मृजत्य मृते असुरान् श्रीहरे नमः शरणं नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ नवमोऽध्यायः श्रीशुकोवाच दस्यासन्निविश्वरूपस्य चित्रेण भारतः सोमपीदं सुरापीदम् अन्नादम् इति सूक्ष्म सवे ब्रह्मर्षिदेवेभ्यो भागं प्रत्यक्षमुच्चकैः अवदत्त यस्य पितरः देवः स प्रशयं तपः स एव हि ततो भागं परोक्षम् असुरान् प्रति यजमानो अवहत् भागं मातृस्नेहवशानुगः तद्देव हेरणं तस्यः धर्मालिकं सुरेश्वरः आलक्ष्य दर्शः वेदस्य तच्चिष्यान्यच्चनत् वृषः सोमवेदं तु यत् तस्यः शिरा आसीत् कविञ्चलः कलविङ्ग सुरावेदम् अन्नादं यत्स तित्रिः
ब्रह्म हत्यामांजलिना जक्रह यतविशरः यताभिस्वरः संवत्सरान्ते ततकम बोधनम् संवत्सरान्ते ततकम बोधनम् स विसुत्तये भूमि अंबु भूमि अंबु त्रिमयोषित्यश्चतुर् हरिः भूमिस्तरीयं चक्रः कादपूरवरेण वै ईरणं ब्रह्म हत्यायाः रूपं मम प्रदृश्यते दुर्यं चेद विरोहेण कपरेण चक्रहोत्रमः देशं ब्रह्म हत्या प्रदृश्यते सस्वत् कामवरेण अहं स्तुरीयम जक्रहोस्त्रियः रजोरूपेण तास्पम्भो मासि मासि प्रदृश्यते द्रव्य भूयो वरेण अपस्तुरीयम चक्रहुर्मणम तासु बुत्पुदं पेनाप्याम दृष्टं तथारिदि शिवन्ने आदवत्त सदस्पष्ट जहावेन्द्राय शत्रवेः गिन्द्रशत्रुविवर्तस्व माचिरं जहि वित्वशम अदान् वाहार्यं वचनात् उत्थितो अदान् वाहार्य वचनात् उत्थितो गौरदर्शनः कृतान्तैव लोकानां युगान्त समये यदा विश्वक विवर्तमानं तमीषु मात्रं दिने दिने रक्तशैल प्रदीकासं संध्या प्राणिक वच्चसम तप्त ताम्रशिखस्मश्रम मत्याह्नार्कोक्रलोचनम ते दीप्यमानं त्रिशिखे शूल आरोप्य रोदसी नृत्यन्तम् उन्नतन्तं च चालयन्तं पदामहिम् तरी गंभीर वक्रिणः पिपदा च नवस्थलम लेखतः जिह्वयक्षाणि रसदा भुवनत्रयं महदा रौद्रदंशेन जम्बमाण मुहुर्मुहुगो वित्रस्ता दुत्रुवर्लोह वीक्ष्य सर्वे दिशो दश येनावृता इमे लोकस्तमसः त्वाष्टमूर्तिना सविवृत्रै इवदे प्रोक्तः पावः परमदारुणः तम निजग्नुर् अवितृत्य सगणः पिपुतश्रवः स्वै स्वै दिव्यास्त्र शस्त्रैके स्व आक्रसत् तानि कृष्णसः ततस्ते विस्मितः सर्वे विषण्णा रस्ततेजसः प्रत्यञ्चम् आदिपुरुषम् उपदस्तुः समाहितः प्रत्यञ्चम् आदिपुरुषम् उपदस्तुः समाहितः देववचहं वायुअम्बर अग्नि अक्षितयस्त्रिलोक्य वायुअम्बर अग्न्यक्षितयो स्त्रीलोक ब्रह्मादय ये भयमुत्पजन्तः हराम यस्मै बलिमन्तको असौ विवेद यस्मादरणं ततो नः अविस्मितं तं परिपूर्णकामं स्वेनैव लाभेन समं प्रशान्तं विनोबसर्वत्यपरं हि बालिशः स्वलाङ्कुलेनादितिरत्ति सिन्धम यस्योरुशृङ्गे जगतिं स्मनाभं मधुर्यदा आवत्य तदार दुर्गम स एव नस्पाष्टं भयात् दुरन्तात् त्रादा आश्रिदान बालिचरो अभिदूणम पुरा स्वयंपुरभिः संयमाम्ब स्युदीर्न वादुर्मिर्यवैः कराले एगो अरविन्दात् पदस्तदार तस्मात् भयात् येन स नो अस्तुपारः ये ईशो निजमायुयानः ससज्ज येनानुसृजाम विश्वम वयं न यस्यापि पुरसमीहतः पश्याम लिङ्गम प्रतिकीशमानिनः यो नः सपत्नपुरुषम् अत्यमानान् देवर्षिदिज्ञं दृशो नित्य एव कृतावतारस्य तनुभिः स्वमायः कृत्वा आत्मसात्पादि युगे युगे च तमेव देवं वयमात्मदैवदं परं प्रधानं पुरुषं विश्वमन्यं गजाम सर्वे शरणं शरण्यं स्वानं स नो दास्यति शं महात्मा शिशुवाचेति तेषां महाराज शरणम् उपदिष्टतां प्रदिच्छं दृश्यभूतादिवि संगचक्रगदाधरः आत्मतुल्यः षोडशर्भिर् आत्मतुल्यः षोडशिभिर्विना श्रीवत्सकौस्तुभौ पर्युवासितं मूर्नित्र शरदम्बुरुहे क्षणं दृष्टान्तम् अवनवो सर्वं दृष्टान्तमवनवो सर्वे ईक्षणाह्लाद विक्लवाः दण्डपत्तपरितः राजन् क्षणैरुत्थाय दुष्टवुः देववचो नमस्ते यज्ञबीजाय वयसे उदते नमः नमस्ते ह्यस्तचक्राय नमः सुपुरुहूदये यद्दे गदीनाम तत्सृणाम ईशिदुः परमं पदम नर्वाचीनो विसर्गस्य
तादर्वेदमर्हति। ओम नमस्ते अस्तु भगवान नारायण वासुदेव आदिपुरुष महापुरुष महानुभाव परम मंगल परम कल्याण परम कारुणिक केवल जगदाधार लोकैकनाथ सर्वेश्वर लक्ष्मीनाथ परमहंस परिव्राजकैः परमेण आत्मयोग समाधिना परिभावित परिस्फुट पर पारम हंस्य धर्मेण उद्गाडितं तम कपड़द्वारे चित्ते अभावृत आत्मलोके स्वयं उपलब्ध निच सुखानुभवो भवान् दुरवबोध इव दवायम विहारायोगो यद यत् शरणो अशरीर इदम् अनवीक्षित अस्मत् समवाय आत्मनैव अविक्रियमाणेन सगुणम् अगुणः सुशिषि पासि हरसि अद तत्र भवान् किं न देवदत्तवत्तिः गुणविसर्ग परिदः पारतन्त्र्येण सकृत कुशला कुशलम् फलम् उपादत अत्याहोस्तित् आत्मा रामः उपसमशीलः समञ्जसदर्शन उदास्त इति भावन विदामः न हि विरोध उभयं भगवच्च अवरिगणित गुणगणे ऐश्वर्ये अणवकाख्य माहात्म्ये अर्वाचीन विकल्प वितर्क विचार प्रमाण आभासकं कुदर्क शास्त्र करण आश्रया दुरपग्रह वादिनम विवादान अवसर उपरद समस्त मायामयः केवल येत्व मायाम् अंतताय कौन वर्तो दुर्गण इव भवति स्वरूपत्वया भावात् समावेशमधीनम मदम् अनुसरसि यतः रज्जुखण्ड सर्वादि धियाम स एव हि पुनः सर्ववस्तुनि वस्तुस्वरूपः सर्वेश्वरः सकल जगत् कारणबोधः सर्व प्रत्यात्मत्वात् सर्वगुण आभासो उपलक्षित एक एव पर्यवशेषितः अतः भावतवः महिमामृत रस समुद्र विप्रुषः सकृत अबलीडया स्वमनसि निश्यन्तमान अनवरद सुखेन विस्मारित दृष्टसुत विषय सुकले सापासः परम भागवता एकांतितो भगवती सर्वपूत प्रिय सुहृदि सर्वात्मनि नितरां निरन्तरं निवृतं मनसः कदमुहवा येते मधुमदनम्बुड स्वार्थ कुशला ह्यात्म प्रिय सुहृदः साधवस्त्वच्चरणाम्बुज अनुसेवां विसृजन्ति न यत्र पुनरयम् संसार वद्यावर्तः त्रिभुवन आत्मभवन त्रिविक्रम त्रिनयन त्रिलोकं मनोहरानुभाव तवैव विपुतयोः तिदिजदनुजादयाश्चापि तिदिज तनुजादयश्चापि तेषाम् अनुपक्रम समयो अयमिति स्वात्ममाया सुरनरमृग मिश्रित चराचराकृतिभिः यदापराधं दण्डं दण्डधर तदर्थः एवमेनम् अभि भगवन् जहेत्वाष्टमुद यदि मन्यसे अस्माकं तापगानं तपनतानां तद तदा महन्दव चरणनलिनयुगल ध्यानानुबत्त हृदय निकटानां स्वलिङ्गं विवरेण आत्मसात्कृतः अनाम् अनुकम्बा अनुरञ्चित विशद रुचिर शिशिर स्मित अवलोकेन विहलित मधुरं मुखरसामृत कलया चान्दस्तापम् अनकार्हसि समयुधम् अद भगवस्त दभास्मभिर अखिल जगत् उत्पत्ति स्थिति लयन् निमित्तायमान दिव्यमायां विनोदस्य सहल जीव निकायनाम् अंतर्हृदयेषु बहिरभि च ब्रह्म प्रत्यात्मस्वरूपिणः प्रधानरूपिणः च यदा देशकाल देहावस्थान विशेषम् तत्त्वप्रधानोपलं प्रकटयानुभवत सर्वप्रत्यय साक्षिण आकाश शरीरस्य साक्षात् परं ब्रह्मण परमात्मनः कियानिह वा अर्थविशेषः विज्ञापनीय स्यात् विस्फुलिङ्गादिभिः इव हिरण्यरेतसः आदि एव स्वयं तत् उपकल्प्य अस्माकं भगवतः परमगुरोस्तवः शरणसदपलाश्चायां विविध वृजन संसार परिश्रमो उपशमनी उपसुदानं वयं यत्कामेन उपसादिताः अदो एष जहित्वाष्टम वसन्तम भवनत्रयम् अस्तानि येन नः कृष्ण देजांस्यास्त्रादुदानि च हंसाय दखरनलियाय निरीक्षकाय कृष्णाय मृष्टयससे
निर्वक्रमाय सत्संग्रहाय भवपान्ते निजासमाप्ता भन्ते परिष्टगतिये हरये नमस्ते। श्री शुकवाच अधिविमीडितो राजन सादरमत्रि दशैर्हरिः स्वम् उपस्थानमाकन्यः प्राहतान् अभिनन्दितः। श्रीभगवानुवाच प्रीतो अहं वः सुरश्रेष्ठ मत्तुपस्थानविद्यया आत्मैश्वर्य स्मृतिः वंशं भविदश्चैव यया मयिः किं दुरापमं मयि प्रीतिः तदाभिः विबुधर्षभः मयि एकान्तमदिनान्यन्मत्तो वाञ्छति तत्त्ववित् न वेदकृपणः स य आत्मनः गुणवस्तुतृक् तस्य तां निश्चितो यच्चेत् यदि सो अभिः तदापितः स्वयं निश्चयसं विद्वान् न व्यत्यज्ञाय कर्म हि राधिः रोगिणो आवद्यम वाञ्छतो हि विषक्तमः मघवर्णयादपत्रमहो तत्यञ्चं ऋषिसत्तमम् विद्याव्रततपस्सारम कात्रं याचितमाचिरम् सवः अधिगतो तत्यङ्ग अस्पिप्याम ब्रह्म निष्कलम् यद्वा अश्वशिरो नाम दयोर् अमरदाम व्यतात् तत्यङ्ग अदर्पणस्त्वष्ट्रे कर्म व्यत्यं तमदात्मकम् विश्वरूपाय यत् प्रादत् त्वष्टा यदत्वम् अतास्तुतः यस्मप्यं याचितो अस्पिप्याम धर्मज्ञः अङ्गानि दास्यति ततस्तरायुधश्रेष्ठो विश्वकर्म विनिर्मितः येन वृत्तशिरो हर्तः मत्तेज बुभुप्रमितः तस्मिन् विनिहते व्ययं तेजो अस्त्रायुधसम्पदः वो यः प्राप्स्यते वत्रं वो न हिंसन्ति च मत्परान् श्रीहरे नमः शर्मः गोपिका जमनस्मरण गोविन्द गोविन्द। अथ दशमोऽध्यायः। श्रीशुकोवाच इन्द्रमेवं समादिश्य भगवान् विश्वपावनः पश्यतम् अनिमेषाणां तत्रैव अन्तर्तते हरिः तदा अभियाचितो देवे ऋषिर् आदर्वणो महान् मोदमानो वाचेतं प्रहसन्निव भारतः अभिः वृन्दारकः यूयं नः जानीत शरीरिणम संस्थायम यस्ताभित्रोः दुःसहश्चेतनापहः जिजीविषुणं जीवाणम् आत्मा प्रेष्ठ हिप्सितः क उत्सहेद तं तातुं भिक्षमाणाय विष्णवे देवौचः किं नु तत् दुस्त्यजम ब्रह्मन् पुंसां भूतानुकम्पिनां भवद्विधानं महदम पुण्यश्लोकेत्य कर्मणाम नरः स्वात्मपरो लोको न वेद परसङ्कटम यदि वेदन याचेतः नोति यदि वेदन याचेत नेदि नाह यदीश्वरः। ऋषिवश धर्मं वस्वोदकामेन युयं यः प्रत्युदाहृदाः येष प्रियमात्मानं त्यजन्तं सन्त्यजां यहम् स्वात्र्वेण आत्मा नादा न धर्मं न यशपुमान् ईहेदबोधतय्या स शोच्यः स्थावरेरपि एतावन् अव्ययो धर्मं पुण्यश्लोकैरुपासितः यो बोधशोकः शाप्याम् आत्मा शोचति हृष्यति अहो दैन्यम् अहो कष्टं पारिक्यः क्षणभङ्कुरैः यन्नोपकुर्यात् अस्वार्थैर्मत्य स्वज्ञादिविग्रहैः शिशुवाच एवं कृतव्यवसितः तत्यङ्ग अदर्पणस्तनुं परे भगवति ब्रह्मण्य आत्मानं सन्नयञ्चहौ यदाक्षासु मनो बुद्धिस्तत्त्वदृक् तस्तवन्तनः आस्थितः परमं जोखं न देहं बुबुधे पदगतम् अदिन्द्रवज्रमुत्यम्य निर्मितं विश्वकर्मणः मुने शक्तिभिरुत्सिक्तो मुनेः सुक्तिभिरुत्सिक्तो भगवद्देजसान्वितः वृतः देवगणैः सर्वैर्गजेन्द्रोपद्यसोपत स्तूयमानो मुनिगणैस्त्रैलोक्यं हर्षयन्निवः वृत्रमप्यत्रवत्सोच्चेतुम् असुरानीकयूतपहि पर्यस्तं ओजसा राजन कृतो रुद्र इवान्तकम् तदा सुराणाम् असुरैः रणः परमदारुणः त्रयदामुखे नर्मदायाम् अपपत् प्रथमे युगे पितृव शिबिर आदित्यैर् अस्पिप्याम पितृवग्निभिः मरुद्भिर्भिः साध्येन विश्वे देवैर्मरुत्पदिं दृष्टः वज्रधरम सक्रम जोषमाणं स्पगाश्रया नाम ऋष्यन्नसुरः राजनं मृदेः पुत्र पुरत्सरः नमुच संवर अनर्वा तीमूर्त ऋषभ अंबरः हयग्रीव शंकुशिरा विप्रचित्तिरयोमुखः पुलोमः वृषभर्वाच प्रहेदिरुद्गलः तैतयदानवायक्ष रक्षांसिच्चमहर्षः सुमालिमालि सप्रमुखः कार्तस्वर वरिच्छतः प्रतिशित्येन्द्रसेनाक्रम मृत्योरवि दुरासदम् आप्यर्थयन् असंप्रान्त
सिंहनादेन दुर्मदः कदाभिः परिकल्पाणिः प्रासमुद्गर दोमरैः सोलैः परास्वरैः कत्कैः सदग्निभिर्पुष्पुण्डिभिः सर्वदा अवागिरण्य शस्त्रैश्च विबुधशवान् नदे अस्त्र अदृश्यन्ते संजन्नः सरजालैः समन्ततः पुङ्गाणुपुङ्गपदितेन ज्योतिं शिव नवोगणैः नदे शस्त्रास्त्रवर्षौका स्यासेदुः सुरसैनिकान् छिन्नाशत्तपदे देवैर् लघुहस्तैः सहर्षदा अधः क्षीणास्त्र शस्त्रौका गिरिशृङ्गतृमो बलैः काप्यवर्षणसुरबलं चिच्चिदुस्तांश्च पूर्ववत् तानक्षदान् स्वस्तिमादौ येषां यः शस्त्रास्त्रभोगैरथ वृत्रनादः त्रमैत्रिषद्भिर् विविधात्रिशृङ्गे अवीक्षतांस्तत्र सुरीन्द्रसैनिकान् सर्वे प्रयास अपवन् अमोकः कदः कदा ते कनेषु दैत्यैः कृष्णानुकूलेषु यदा महोत्सव क्षुत्रैः प्रयुक्तरसुधिः वृक्षवाचः देस्वप्रज्ञासंवेदमनिरीक्षः हराभक्त हरियुक्तदर्भाः पलायनायाचिमुखे विसृज्यः पदिं मनस्ते तत्र आत्मसारः वक्तुः असुरस्थान असुर अनुगान्य मनस्तिः प्रदापदप्रक्ष बभाष एतत् पलायनं प्रक्ष बलं च मग्नं भयेन तीव्रेण विहस्य वीरः कालोपपन्नम दर्शनम मनस्विनम् उवाच वाचम पुरुषप्रवीरः हे विप्रचित्ते नमुचे कुलो मन्ये मयान अर्बन् चम्बर मे शृणुत्वं जातस्य मृत्युद्वये येष सर्वतः प्रतिक्रियायस्य न चेह कृप्ता लोको यशश्चाद तदो यदि क्षमं को नाम मृत्युमन्न वृणीत युक्तं त्वौ सम्मदाभिः मृत्युदुरावौ यत् ब्रह्मसन्तारणया जितासुः खले वरं जो हरदो विचक्ष्यात् यदक्रनिर्वीर स ये अनिवृत्तः श्री हरि नमः शर्म शर्म गोपिका श्रीमस्मरण गोविंद गोविंद आदि एकादशाध्यायः श्रीशुकोवाच दयेवं संसदो धर्मम वचः पत्युरचेतसः नैव कृष्णन् भयत्रस्त पलायन परा नृप विसिद्यमानं प्रदनहम् आसुरीम् असुरशवः कालानुकूले स्त्रीदशैः काल्यमानम् अनादवत् दृष्ट्वादप्यत संकृतः इन्द्रशत्रुरमर्षितः तान् निवार्योजसा राजन् निर्वच्छेदम् उवाचः किं च उच्चरितेर्मादुर्दावद्भिः पृष्ठदो हरिः न हि पीतपदः श्लाघ्यः न स्वर्गः स्वरमाणि नाम यदि वः प्रदने शक्तः सारम्भा क्षुल्लखा हृदि उक्रेदिष्टद मात्रमेन्न चेत् ग्राम्यसुखे स्पृहा एवं सुरगणानकृतविषयन् वपुषा रिपुन् वेणदत्त सुमहाप्राणो येन लोका विच्छेदसः तेनः देवगणः सर्वे वित्रविस्फोटनेन वै निवेदनमूर्छितः भूमः यदि वासनिना हदा ममत्तपत्यां सुरसैन्यमातरं निवीरिताक्षं रणरङ्गदुर्मदः कां कम्बयन् उच्यतशूल ओजसः वसनानं वनं योधपतिर्यतोन्मतः विलोक्यतम पद्धतुरो अत्यमश्रितः स्वसत्रवे अवित्रवदे महागदां चिक्षेप ताम् आवदतिमे सुदुत्सहं चक्राः वामेन करेण लीलया स इन्द्रशत्रुः कुपितः पृशं तयः महेन्द्रवाहम् कदयुक्रविक्रमः जहान कुम्भस्थल उन्नदन् मृदे तत्कर्म सर्वे समभोजयन् नृप ऐरावतवृत्त कदापि मृष्टो विहुर्निदो अत्र हि कुलिसाहदो यदा अपासरत् भिन्नमुखं सहिन्द्रो मुञ्चनशुक् शब्दधनुप्रसादः स न सन्नवाहाय विषन्नचेदसे प्रायुङ्क्तभूयः स कदा महात्मा इन्द्र अस्मृतस्यन्ति कराभिमर्शं वेदक्षद बाहो अपदस्ते सदं द्रवेन्द्राः बहाम्यया सदं द्रवेन्द्राहु अहं यया रिपुम वज्रायुतम भ्रातृहणम विलोक्य स्वरं च तत्कर्म नृशं च मंहः शोकेन मोखेन हसन् जगात् तत्र वाच दिष्ट भवन्मेः समवस्थितो रिपुर् यो ब्रह्मः गुरुः भ्रातृः च दिष्ट नृणो अत्याहम् असत्तम त्वया मच्चोल निर्भिन्न तृताचिरात् यो नो अकृतस्य आत्मविदो तुजादेर् कुरोर् अपापस्य च दीक्षितस्य विश्रम्य कत्केन शिरंस्य अपृच्छत्
पशुरिवाकर्ण स्वर्गकामः हरे श्रीधया कीर्तिर्विर्वर्जितं त्वां स्वकर्मणा पुरुषादश्च गर्ह्यं कृच्छनः मच्चुल विभिन्न देहम् अस्पष्ट वह्निम समदन्ति कर्त्राः अन्य अणिये तेह दशं समज्ञा ये शुच्यदास्त्र प्रहरन्ति मह्यम दैर्बोधनादान सकलान निषादम त्रिशूल निर्भिन्न कलिर्यजामि अहो हरे महे कुलशेन बीरः हर्ता प्रमत्यैव शिरो यदीह तत्राणो बोधबलिं विताय मनस्विनं पातरच प्रपत्स्ये सुरेशकस्मन्न हिनोषि भद्रम पुरस्थिते पैरिण मयि अमोघम मा संशयिष्टः न गदेप वज्रम स्या निष्फलम कृपणार्तेव याञ्छ्या अन्वेषवज्रस्तव सक्र तेजस हरिर्दधीचे तपसा च देजितः तेनैव शत्रुं जहि विष्णुयन्त्रितो यदो हरिर्विषयः श्रीर्गुणास्ततः अहं समाधाय मनो यदा आह सङ्घर्षणस्तच्चरणारविन्ते तद्वज्ररंहोल्लुलितं ग्राम्यपाशो कदिम यां यापवित्त लोकः पुंसां खिलैकान्तधियं स्वगानां या सम्पदो दिभिः भूमौ रसायाम नरादियत् त्वेषबुद्वेग आदिर्मद कलिर्व्यसनम संप्रयासः त्रैवर्गिक आयास विघातम् अस्मद् तदिर्विदत्ते पुरुषस्य सक्र तदो अणुमेयो बहवः प्रसादयो दुर्लभः अकिञ्चन गोचरो अन्यः अहं हरे तव पादैक मूल दासानुदासो भविदास्मि भूयः मनोस्मरेदासु पतिर्गुणांस्ते प्रणीत वाकर्म करोदकायः नागपृष्ठं न च पारमेष्ठ्यं न सार्वभौमो न रसाधिपत्यं न योगसिद्धिः अपुनर्भवं वा समञ्जसत्त्वापरह्य काङ्क्षे अजातपक्षा इव मातरं खगः स्तन्यं यथा वत्सदरक्षुदात्तः प्रियं प्रियेव विशदं विषण्णः मनो अरविन्दाक्ष तदृक्षते त्वां ममोत्तमश्लोकजनेश सख्यं संसारचक्रे भ्रमदस्वकर्मभिः तन्माय्य आत्मजं धारगेहेषु आसक्तचित्तस्य ननाद भूयात् तन्माय्य आत्मजदारगेहेषु आसक्तचित्तस्य ननाद भूयात् श्री हरि नमः शरण गोपिका स्मरण गोविंद गोविंद अथ द्वादशोऽध्यायः ऋषिरुवाच एवं जिहासुर्नृप देहमाजो मृत्युं परम विषयानं मन्यमाणः शूलं जगख्याप्य वदत् सुरेन्द्रं यदा महापुरुषं कैडवो अप्सु तदो जिहान्दग्नि कठोर जिह्वम् आवित्य शूलं तरसा सुरेन्द्रः श्रुत्वा महेन्द्राय विनत्य विरहो हदो असि पापेति रुषा जगाद क आवदत् तत् विचलत् गृहोल्कवत् निरीक्ष्य दुष्पेक्ष्यम् अजात विक्लवः वज्रेण वज्रैः शतपर्वणान् छिनत् भुजं च दस्योर्घराज भोगम् दस्योर्घराज भोजं भोगम् दस्योरघराज भोगम् चिन्नैक बाहु परिकेण पुत्रः संरप्तः सत्य गृहीत वज्रम हनो तथादेन्द्र मदामरेपम वज्रं च हस्तन्यपतन्न महोनः रत्तस्य कर्मादि महात्पुदं तत् सुरासुरश्चारण सिद्धसत्सङ्गः अपचयंस्तत् पुरुहूत सङ्कटं निरीक्ष्य हेदि विचक्रुषुर्भृशम् इन्द्रो न वज्रम जगृहे विलज्जितश्च्युतं स्वहस्तात् हरिसन्निधौ पुनः तमाह कृत्वा हरः आत्मवज्रो जहि स्वसत्रं न विषादकालः युत्सदम कुत्रचिदाद दायिनां जय सदैकत्र न वै परात्मनां विनैकमुत्पत्तिलयस्तिस्वरं सर्वज्ञमात्यं पुरुषं सनातनं लोकसबाला यस्येमहे स्वसन्ति पवशा वशे तजा इव शिचा बद्धः सकालैककारणं ओजसहोपलं प्राणममृतं मृत्युमेव च तमज्ञाय जनो हेदम् आत्मानं मन्यते जडं यदा तारुमयी नारी यदा यन्त्रमयो मृगः एवं भूतानि भगवन्नीश एवं भूतानि भगवन् ईश तंत्राणि वित्तिभोः पुरुषः प्रकृतिर्व्यक्तम् आत्मा बोधेन्द्रियाशयः शक्नुवन्त्यस्य सर्गादुः न विनः यदनुग्रहात् अवित्वन्येवम् आत्मानं पञ्चते अनिशमीश्वरं बोधहे सुजति बोधानि ग्रसते तानि दैः स्वयं आयुश्रीकीर्तिरैश्वर्यम् आशिष पुरुषस्य या भवन्त्येव एतत्काले यदा निच्चोर्विभजयाः तस्मात्
जय अपजयोर अभी समस्यात सुख दुःखाप्याम मृत्यु जीवितयोस्तदा सत्यम रजस्तम यदि प्रकृतेनात्मनो गुणः तत्र साक्षिणमात्मानं यो वेदन् न स बध्यते तस्य मम विनिज्यतं शक्रः वृक्ष्णायुधं भुजं मृदे खडमाणं यथा शक्ति तव प्राणजिहीर्षया प्राणक्लहो अयम समरः इक्ष्पक्षो वाहनासनः अत्र ज्ञायते अमुष्यः जयो अमुष्य पराजयः श्रीशुकोवाच इन्द्रवृत्तवचः श्रुतः कदा लेखम् अपोचयत् गृहीत वज्रः ग्रह संस्तमाह कद विस्मयः इन्द्रवाच अहो दानव सिद्धासि यास्यते मतिविरतृषि भक्त सर्वात्मनात्मनं सुकृतं जगदीश्वरं भवान् अदाशिन् मायां वै वैष्णवीं जनमोहिनीं यत् विहायासुरं भावं महापुरुषतां गतः कल्पितं महदाश्चर्यं यत् रज प्रकृतेस्तव वसुदेस्तव वासुदेवे भगवतिः सत्त्वात्मनि दृढामतिः यस्यः भक्तिर्भगवतिः हरो निश्चयसेश्वरे विक्रीडित अमृतां बोधौ किं शत्रुः घातकोदकैः शिशुवाच इति ब्रुवाणम् अन्योन्यं धर्मजिज्ञासया नृप युयुधादेः महावीर्यात् इन्द्रवृत्रौ युधाम्बदे आवित्य परिगम्बतः काष्णायासम् अरिन्तम इन्द्राय प्राहिणोत्तु घोरं वामहस्तेन मारिषः सदुः वृत्रस्य परिकं करं च करभो बमं चेच्छेदः युगपत् देववज्रेण शतपर्वणा द्वाभ्याम् उत्कृष्टमूलाभ्यां बभोः रक्तस्रवो असुरः छिन्नभक्षो यथा गोत्रः गात् पृष्ठो वज्रेण हतः कृत्वातरां हणुम्बुमः दैत्यो दिव्योत्तरां हणुम् नभो गम्भीरवक्त्रणः लेलिहोल्पणं जिह्वया दंष्ट्राभिः कालकल्पाभिर्ग्रसन्निव जगत्त्रयम् आदिमात्र महाकायः अक्षिपंस्तरसा गिरिं गिरिराड् पादचारीव पद्यं निर्जरयन् महिम चक्रासस समासात्य वज्रं सहवाहनं महाप्राणो महावीर्य महासर्प युवत्विपं वृत्रहस्तं तमालक्ष्य सप्रजापतियत्सुरः हा कष्टमिति निर्विण्णश्चुकृषुः समहर्षयः निगन्नः अप्यसुरः अप्यसुरेन्द्रेण न मम रोदरम् अतः महापुरुषसन्नतो योगमाय बलेन च पित्वः वज्रेण तत्कुक्षिमे निष्क्रिम्य बलवित्त विभुः उच्चकर्तशिरशत्रुर्गिरिशृङ्गं युभोजसा वज्रस्तु तत्कन्दरं वासु वेग क्रन्तन समन्तात् परिवर्तमानः न्यपातिकत् तावत् अहर्गणेन योः ज्योतिषामयेन वात्रहत्ये तदा चकेतुन्तु यो विनेदुर गन्धर्वसिद्धः स महर्षिसङ्गाः वात्राग्निलिङ्गैस्तमभिष्टुवाणा मन्त्रिर्मुदा कुसुमिरप्यवर्षन् वृत्रस्य देहं निष्क्रान्तम् आत्मज्योतिरजिन्तम पश्यतम सर्वलोकानाम् अलोकम समपत्यत श्री हरि नमः शरण नमः गोपिका स्मरण गोविंद गोविंद अथ त्रयोदशाध्यायः श्रीशुवाच वृत्रे हते त्रयो लोका विनाशक्रेण पूरितः सपालाह्यभवन् सत्यः विश्वर निवृत्तेन्द्रियः देवर्षिपुत्रभूतानि पर्यं प्रजग्मुः स्वदिष्ण्यानि ब्रह्मेशेन्द्रादयस्ततः राजवाच इन्द्रस्य अनिवृत्तेर्हेतुं शोधमिच्छामि भो पुणेः येनासन् सुखिनः देव हरे दुःखं कुतो अभवत् श्रीशुवाच वृत्रविक्रम संविघ्नः सर्वे देवा सहर्षिभिः तद्वदया अर्धयन् इन्द्रं नैच्छन्ति बीदो बृहत्पदात् इन्द्रवाच स्त्रीभुजलत्रमैर्येनो विश्वरूप वदोद्भवम् विभक्तमनुगृह्णद्भिः वृत्रहत्यां क्व माज्म्यहम् श्रीशुवाच ऋषिस्तत्तुभागन्य महेन्द्रमिदम् अब्रुवन् याजयिष्यामि वक्त्रं ते हयमेधेन अस्मभ्यैः हयमेधेन पुरुषं परमात्मानमीश्वरं दृष्ट्वा नारायणं देवं मोक्षस्य अभि जगत्पदात् ब्रह्मः पितृः गोक्नुः मातृः आचार्यः भगवान्ने स्वादः पुल्कसुको वाभिः सुत्यरण्यस्य कीर्तनात् तम अश्वमेधेन महामगेन सत्तान्वितः अस्माभिरनुष्ठितेन हत्वाभिः सम्भ्रम स ब्रह्म सरासरं त्वं न लिप्स्यसे किं करनिग्रहेण श्रीशुवाच एवं संचोदितो विप्रतिर्मरुत्वान् अहणत्रिभुं
ब्रह्म हत्य हदे तस्मिन् आससाद वृषाकपिम तयन्त स्मा सहत् दापम निवृत्ति नाम उमाविशत् हरिमन्तं वाच्यतं प्राप्तं सकयन्त्यभिनो गुणाः तम तदर्शानुधावन्तिं चण्डालीमिव रूपिणीं जरयः जरया वेपमाणाङ्गिम यक्ष्मग्रस्ताम् अशुक्पदां विहिर्य वरदान् के संस्तिष्ठ दृष्टेति पाशिनीं मेनगन्त्य असुगन्तेन कुर्वतीं मार्गदूषणम् अबहो गतो दिशः सर्पः सहस्राक्षो विशाम्बदिः प्राहुदेशीं दिशं तूर्णं प्रविष्टो नृपमाणसम् स आवसत् पुष्करन् आलब्धन्तून् आलप्तभोगो यदि हाग्निदूतः वर्षाणि साहस्रम् आलक्षितो अन्तः स चिन्तयन् ब्रह्मवदात् विमोक्षम् तावत्रिनागं रघुष शशास विद्याधवो योगबलानुभावः स संबदैश्वर्य मदान्तबुद्धिः नीतस्तिरश्चां गतिमिन्द्रपत्न्यः तदो गतो ब्रह्मगिरो बहोधः ऋतं परत्यानं निवारितागः पावस्तु दिक्ते पदया अधोजास्तं नाप्यभूताविदं विष्णुपत्न्या तं च ब्रह्मर्षि अप्यत्यः हयमेदेन भारतः यदा वत् दीक्षयान् चक्रुः पुरुष आराधनेन अध्यज्यमाने पुरुषः सर्पतेपमयात्मनि अश्वमेधे महेन्द्रेण विदते ब्रह्मवादिभिः सभिः त्वाष्ट्रपदः भूयानभिः पापचयोन्टपः नीतस्तनेदेनैव शून्याः लीहार इव पालनः स वाचमेधेन यदोदि देनः विदायमानः मरीचिमिश्रैः यष्माव्यक्तिं पुरुषं पुराणम् इन्द्रोः महानास विदुदपावः इदं महाज्ञानम् अशेषपापणं प्रक्षालनं तीर्थपदानि कीर्तनं भक्त्युच्चयं भक्तजनानुवर्णनं महेन्द्र मोक्षं विजयं मरुत्पदः परेयुराख्यानमिदं सदा बुधः शृण्वन्त्यदो पर्वणिन्द्रियं धन्यं यशस्वं निखिलागमोचनं विर्गुञ्चयं स्वस्तेनं तथा आयुषम् श्रीहरि इति श्रीमद्बाहुति महापुराणे परमहंस संहितायां षष्ठस्कन्धे इन्द्रविजयो नाम त्रयोदशाध्यायः श्रीहरिर्नमः शरणमः गोपिका चरणस्मरणं गोविन्द गोविन्द अत्र चित्रकेतु वाक्याण பும்சவனவர்தான் அதெல்லாம் வரும் இல்லையா? சரி. ராம சீதாபதி ராம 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 ராம
राम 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 ಅದು ಚತುರ್ದಶೋಧ್ಯಾಯ ಪರಿಷದ್ವಾಚ ಅದು ಚತುರ್ದಶೋಧ್ಯಾಯ ಪರಿಷದ್ವಾಚ ರಜಸ್ತಮ ಸ್ವಭಾವಸ್ಯ ಬ್ರಹ್ಮಣ ಮೃತಸ್ಯ ಪಾಪಣಃ ನಾರಾಯಣೇ ಭಗವತಿ ಕದಮಾಸಿತ್ತು ದೃಢಾಮದಿಃ ದೇವಾನಾಂ ಸತ್ತು ಸತ್ವಾನಾಂ ಋಷೀಣಾಂ ಚಾಮಳಾತ್ಮನಾಂ ಭಕ್ತಿರ್ಮುಖಂತ ಚರಣಃ ನ ಪ್ರಾಯೇಣ ಉಪಚಾಯತೆ ಅಜಭಿಃ ಸಮಸಂಖ್ಯಾತಃ ಪಾರ್ಥಿವೈರಿಹ ಸಂತವಃ ದೇಶಂ ಜಹಿ ಕೇವಲೇ ನೆಹಂತೆ ಶ್ರೇಯ ವೈ ಮರ್ಜಾತಿಯಃ ಪ್ರಾಯ ಮುಮುಕ್ಷವಸ್ತೇಷಾಂ केचनैव त्यजोत्तमः मुमुक्षूणां सगर्षेषु कश्चन मुच्यते सिद्ध्यधिः मुक्तानामपि चित्तानां नारायणपरायणः सुदुर्लभः प्रशान्तात्मा कोटीष्वपि महामुने मृतस्तस्य कथं पापः सर्वलोकोपतापनः इत्थं दृढमतिः कृष्ण आश्रित संक्राम उल्पने आत्र न संशयो भूयान् स्वदं कौतूहलं प्रभोय पौरुषेण समरे सगर्षाक्षमदोषयत् पौरुषेण समरे पौरुषेण समरे साक्षाक्षमदोषयत् सोदुवाच परीक्षितादव संप्रश्नं भगवान् बादरायणः निसंशयः शतदानस्य प्रतिनन्त्यवचो अब्रवीत् श्रीशुकुवाच शृणुष्वावहितो राजन् इतिहासमिमं तदा श्रुतं तत्त्वैपायन मुखान् नारदाद्देवलादपि आसीत् राजा सार्वभौमः सौरसेनेषु वैनृपः चित्रकेतुरिति ख्यातः यस्यासीत् कामतुङ्मही तस्य भार्या सहस्राणि दशा भवन् शान्तानिश्चापि नृवो न लेभे तासु सन्तति में रूपोदार्य वजो जन्म विद्यैश्वर्य श्रियादिभिः सम्पन्नस्य गुणे सर्वेश्चन्तः वन्त्यापदेरभूत् न तस्य सम्पदः सर्वः महिष्यः वामलोचनः सार्वभौमस्य बुश्चेयम् अभवन् प्रीतिहेतवः तस्यैकदा तु बहुलमग्न अङ्गिरः भगवान् ऋषिः लोकान् अनुचरन् लोकान् अनुचरन् उपगच्छत्यतुच्छया
तंभोजयित्वा विधिवत् प्रत्युत्थान अर्हणादिभिः कृतादित्यम् उपासीतत् सुखासीनं समाहितः महर्षिस्तम् उपासीनं प्रश्रया वणतं श्रुतौ प्रतिभुज्य महाराजा समापाश्येदमब्रवीत् अंगरावाच अभिदेह अनामयम स्वस्ति प्रकृतिनम तदा आत्मनः यदा प्रकृतिभिर्गुप्तः पुमानराजापि शब्दभिः आत्मानं प्रकृतिस्तत्त यदा यशय आप्नुयात् राज्ञा तदा प्रकृतिघो नरदेवा हितादयः अविदारः प्रजामात्यः भृत्या सैन्यो अद मन्त्रिणः पौरः जानपता पोपः आत्मजः वशवर्तिनः यस्य आत्मानुवसश्चेत्यात् सर्वे तत्वशगा इमे लोका सफला गच्छन्ति सर्वे बलिमदन्त्रितः आत्मनप्रियदेनात्मफलतस्पदये पपा लक्ष्ये अलक्तकामं त्वां विचिन्तया सबलं मुखम् एवं विकल्पितो राजन विदुषः मुनिनाभिः सह प्रश्रया वणतो अप्यः प्रजाकामस्ततो मुनिम् चित्रकेतुर्वाच भगवन् किं न विदितं तव ज्ञानसमाधिभिः योगिनां तस्तपापानं बहिरन्त शरीरिषु तदापि पृच्छतो ब्रूयां ब्रह्मणात्मनि चिन्तितं भवतो विदुषश्चाभिः चोदितस्त्वत्तनुग्रह अनुज्ञया लोकपालिरभिप्रात्यः साम्राज्यैश्वर्य सम्पदः न नन्तयन्त्यप्रजम माम शत्रुकामं विवापरे तदबाहि महाबाह पूर्वैः सह गदं तमः यदा तरेम दुस्तारं प्रजया तत् विदेहिनः श्रीशुवाच इत्यतितः स भगवान् कृपालुर्ब्रह्मण सुतः श्रावयित्वा चरं त्वाष्टारम् आयोजत् विभुः ज्येष्ठश्रेष्ठश्चया राज्ञः महेशीनं च भारतः नाम्नः कृतत्युतिस्तस्यै यज्ञश्चेष्टमदात् त्वजः अदह नृपतिं राजन् भवेदैकस्तवात्मजः हर्षशोकप्रदस्तुभ्यं यदि ब्रह्मसुतो ययो सापि तत्प्राशनादेव चित्रकेतुरधारयत् गर्वं कृतत्युतिर्देवीं कृत्तिकाग्नेर्यवात्मजम् तस्यानुदिनं गर्भः शुक्लपक्ष युवोर्भः बभृते स्वरसेनेशे तेजसा सनहिर्नृप अधकाल उपवृत्ते कुमारः समजायतः जनयन् स्वरसेनानां शृण्वतां परमं गुमुदम् हृष्टो राजा कुमारस्य स्नातः शुचिरलङ्कृतः वाचयित्वा आशिषो विप्रहि कारयामास जातकं देभ्यो हिरण्यं रजतम आभरणानि च ब्राह्मण हयान् गजान् प्राधान्य जननाम् अर्पुदानि षड्भवशः कामन्येषां पर्जन्य इव देहिनां धन्यमसस्यमायुषम कुमारस्य महामणः कृच्छलप्ते अधः राजर्षस्तनयो अनुदिनं पितुः यतः निष्पस्य कृच्छाप्ते धने स्नेहो अन्ववर्तते मातुस्तु अधिधरम पुत्रे स्नेहो मोह समुद्भवः कृतत्युदे सपत्नीनां प्रजाकामज्वरो अभवत् चित्रकेतुर् अधिप्रीतिर्यदा दारे प्रजापति न तदान्येषु संजज्ञे बालं लालयद अन्वहं न पर्यदप्यन् आत्मानं गर्हयन्त्यो अप्यसूयया आणबध्येन दुःखेन राज्ञः अनादरणेन च दिक्प्रजां प्रापं पत्युश्चागृह सम्पदां सुप्रजाभिः सपत्नीभिर्दासीमिव तिरस्कृतां दासेनं कोनो संवाद संतापः स्वामिनः परिचर्यः अभीष्टं लक्ष्यमाणानां दास्या दासीवदुर्भगः एवं सन्दख्यमाणानां सपत्न्यः पुत्रसम्पदः राज्ञो असम्मदे वृत्तिनां वित्वेषो बलवान् बुद्धि वित्वेष नष्टमदयः स्तुयः दारुणचेतसः करं ददुः कुमाराय दुर्मर्षा द्रुपदीं प्रदिः अजानन्ति सपत्नीनामकं महत् सुप्तः एवेति सञ्चिन्त्यः निरीक्ष्य व्यचरत् गृहे शय्यानं दस्यचरमं बालम् उपदाद्य मनीषिणी वत्रमाणयम्य भद्रे इति रात्रिमचोदयत् सा शयनम् उपव्रज्य दृष्ट्वा चोत्तारलोचनम् प्राणेन्द्रियात्मभिस्त्यक्तम् हदास्मित्य अबदत् भुवि दास्यस्तथा आगन्यः वृषाधुरं स्वरम् ग्रन्थ्या खराब्जाम्बुर वच्चकेरपि प्रविश्य राज्ञे त्वरया आत्मजान्तिकम् ततः सहसा मृतम सुदम पपादभूमो परिवर्तका शुचा मुमोह विपृष्टशिरोरुकाम्बरा तदो नृपान्तपुरवर्तिनो जना नराश्च नार्यश्च निशम्य
रोदनम आगत्य तुल्य व्यसन सोदिक्कितास्ताश्च व्यलीकम रुदुः कदाकसः श्रुत्वामृतं पुत्रमलक्षितान्तकम् अलक्षितान्तकम् विनष्टदृष्टिः प्रपदन्ने स्खलन्पदी स्नेहानुबन्धैति तया सुचा वृषम विमूर्छितो अणुप्रकृतिर्विजैर्वृतः अपादपालस्य च पादमूले हृदस्य विश्वस्त शिरोरुहाम्बरः तीर्थं स्वसन् बाष्पकलोपरोदतो निरुत्तकण्डो न शशाक भाषितम् पदिं निरीक्षोर सुचार्पितं तथा मृतं च बालम् स्वदमेकसन्दतिं जलस्य जाग्नि प्रकृतश्च हृतृजम् सदितदान विरलापचित्रता स्तनत्वयम् कुङ्कुमं गन्धमण्डितं निषिञ्चति साञ्चन बाष्पबिन्दुभिः विहिर्य केशान् विगलत् सजस्वदं सुचोच्च चित्रं कुलदेव सुस्वरम् अहो विदादस्त्वम् अदीप बालिशो यस्त्वात्मसृष्ट्य प्रतिरूपमीहसे परे अणुजीवत्यवरस्य वा मृतिर् विपर्यश्चेत्त्वमसि ध्रुवपरः न हि क्रमश्चेदिह वृत्तिजन्मनः शरीरिणामस्तु तदा आत्मकर्मभिः स्नेहपाशो सर्गवृत्तैः स्वयं कृतस्ते तमम विवृच्यसि त्वं तादनार्हसि च मम कृपणाम् अनादाम त्यक्तं विचक्ष पितरम त्वदव शोकदप्तम् अंजस्तरे में भवदा प्रजदुस्तरम यत् त्वान्तं न याह्य करुणेन यमेन दूरम उत्तिष्ठतादन्तमे इमे शिशवो वयस्यास्त्वम् आह्वयन्ति वयस्यास्त्वाम् आह्वयन्ति द्रवणन्तन संविहत्तुं सुप्तचरं शशनया च भवान् परीदः वंशः स्तनम पिब सुचो हरनः स्वगाणाम नाहं तलज ततुषे हदमङ्कलादे मुक्तस्मितं मुदितवीक्षणम् आननाब्जं किं वा गदो अस्य अन्वयमन्यलोकं नीदकृणेन न शृणोमि कला गिरस्ते शिशुवाच विलपन्त्या प्रथमपुत्रमितिः चित्रविलापनैः चित्रकेतुर्पृशं ततः मुक्तखण्डो रुरोतः तयोर्विलपतो सर्वे तम्पत्युस्तदनुव्रताः रुदुः स्मरः सनार्यः सर्वमासित् अचेतनम् एवं कस्मलमापन्नः नष्टसंज्ञमनायकम् ज्ञात्वाङ्गिरा नाम मुनिराजकामं सनारतः ज्ञात्वाङ्गिरा नाम मुनिराजकाम सनारतः श्री हरि नमः शरण नमः गोपिका स्मरण गोविंद गोविंद अथ पंचदशोऽध्यायः श्रीशुवाच ऊचुर्मृतकोपन्ते परितमं मृतकोपमं स्वाहा विबोधं राजनम बोधिकन्तं सदुक्तिभिः कोऽयं स्यात् तपनाजन्त्र भवान् यमन शोचति त्वं चास्य कथमः सृष्टः पुरेतानि मद परम यदा प्रयान्ति संयान्ति शोधपेखेन बालुकः संयुज्यन्ते वियुज्यन्ते तदा कालेन देहिनः यथा दानासु वै दानः भवन्ति न भवन्ति च एवं बोधेषु बोधने चोदितानि समायः वयं च त्वं च ये क्षेमे तुल्यकालश्चराचरः जन्म मृत्युर्यदा पश्चात् प्राङ्नैवम् अधुनापि भोः बोधे बोधानि बोधेशः सृजत्यवधि हन्ति च आत्मसृष्टिरस्वतन्त्रैर् अनपेक्षा भी बालवत् देखेन देखनो राजन देखा देखो अभिचायते विचा देवक्यता बेचम देख्यत्तैव शाश्वतः देह देहि विपाको अयम अविवेक कृतपुरा जाति व्यक्ति विपाको अयम यदा वस्तुनि कल्पितः श्रीशुकोवाच एवम् आस्वासितो राजः शत्रुखेदत्वजोक्तिभिः प्रमृज्य पर्णः वक्त्रम् आदिम्लानम् अभाषत राजवाच कौयुवम् ज्ञानसम्पन्नो महिष्ठौ च महीयसम् अवधूतेन वेशेन गूढाभिः समागतो चरन्तु श्रवणो कामं ब्राह्मणः भगवत्प्रियः मातृशां काम्यबुद्धिनां बोधयोन्मत्तलिङ्किनः कुमारनार्दरुपरङ्गिरः देवलहसितः अवान्तरतमः व्यासः मार्कण्डेयो आदगौतमः वसिष्ठभगवन् रामः कपिलो बादरायणिः दुर्वासो याज्ञवल्क्यश्च जातुकर्ण्यस्तदा अरुणिः
रोमसश्चवनो दत्त आसुरी सवतंचलिः ऋषिर्वेदशिरा बोध्यो मुनिः पंचशिरास्ततः हिरण्यनाभ कौसल्यः सुदृदेव रुदत्वचः एते परेच्च सिद्धेशाश्चरन्ति ज्ञानहेतवः तस्मात्तिवं ग्राम्य पशोर्मम मूढदय प्रभु अन्ते तमसि मग्नश्च ज्ञानदीप उदीर्यदा मे अंगिरा उवाच अंगदे अंगम ते पुत्र कामस्य पुत्रदः अस्मि अंगरा नृपः येष ब्रह्मसुधा साक्षात् नारदो भगवान् ऋषिः एतं त्वं पुत्र शोकेन मग्नं तमसि दुस्तरेः अनुस्मृत्य महापुरुषकोचरमनुग्रहाय बभद प्राप्ता भावामिह प्रभो ब्रह्मण्य भगवद्भक्तो नावसीदितुमर्हतिः प्राप्तौ अवाहमिह प्राप्ता भावामिह प्रभो ब्रह्मण्यो अनुग्रहाय बभदः प्राप्ता भावामिह प्रभो ब्रह्मण्य भगवद्भक्तनावसीदितुमर्हति तदैव तेत् परं ज्ञानं तथापि गृहमागतः ज्ञात्वा अन्य अभिनिवेशमध्ये पुत्रमेव तथावहम् अर्जुना पुत्रिणां तावहो भवदैवानुपूयते एवं तारागृहा रायो विविधैस्पर्य सम्पतः शब्दादयश्च विषयाश्चला राजविभूतयः महिराज्यं बलं कोशो भृत्यामात्या सुहृजनः सर्वे अभिः सुरसेने मे शोकमोहपयातितः गान्धर्वनगरप्रख्याः स्वप्नमाया मनोरथः दृश्यमाना भिन्नात्तेन न दृश्यन्ते मनोभवः कर्मविद्यायदो नाना कर्माणि मनसो अवपन्ने अयं हि देहिनो देहं द्रव्यज्ञाने क्रियात्मकः देहिनो विविध क्लेश संतापकृत उदाहृतः तस्मास्तेन मनसा विमृश्य कदिमात्मनः त्वयिदेह ध्रुवार्थ विश्रम्भम तेजोपशमम् आविश्य अर्धवाच येदा मंत्रोपनिषदं प्रदिच्य प्रयदो मम यां धारयन् सप्तरात्रात् द्रष्टा संघर्षणं प्रभुम यत्पादमूलम् उपसृत्य नरेन्द्र पूर्वे सर्वादयो ब्रह्ममिमं तृतीयं विसृज्य सस्य सदीयम् अदुलान् अधिकं महित्वं प्रावुर्भवान् अपि परं न चिरादुपैति श्री हरि नमः शर्म नमः श्री हरि नमः गोपिका जीवन स्मरण गोविंद गोविंद अथ षोडशोऽध्यायः श्रीशुवाच अधिदेव ऋषिराधिन संभरेदं नृपात्मजं दर्शयित्वेदि स्ववाच न्यादीनाम् अनुशोचतां नारदवाच जीवात्मन पश्यवत्रं ते मातरं पितरं च देहे सुहृदः पान्तवास्तप्ता शुचा त्वत्कृतज्ञा पृशं कलेवरं स्वमाविश्यः शेषमायु सुहृद्वरः भुङ्क्ष्व भोगान् पितृप्रात्रप्रतान् अधितिष्ठ नृपासनं जीववाच कस्मिन् जन्मन्यमी महिम कस्मिन् जन्मन्यमी महिम पितरौ मातुः अपवन्ने कर्म ब्राह्म्यमाणस्य देवदित्यं नृयोनिषु बन्धुज्ञादि आरिमत्यस्तं मित्रो उदासीन विद्विषः सर्व एव हि सर्वेषां भवन्ति क्रमशो मितः यदा वस्तूनि पन्यानि हेमादीनि ततस्ततः पर्यटन्ति नरेष्वेवं जीवो योनिषु भगतृषु नित्यस्यार्थस्य सम्बद्धो क्षणित्यो दृश्यतेन्द्रषु यावत्यस्य हि सम्बद्धो सममत्वं तावदेव हि एवं योनि खदो जीवः स नित्यो निरहङ्कृतः यावत्यत्रोपलभ्यते तावत्स्वत्वं हि तस्य तत् येष नित्याव्यः सूक्ष्म येष सर्वाश्रयः सदृक् आत्ममाया गुणैर्विश्वमात्मानं सृजति प्रभुः न ह्यस्यादिप्रियं कश्चन न प्रियः स्वपरो अविवा एक सर्वदीयं दृष्टः कर्तॄणां गुणदोषयोः नादत्त आत्मा हि गुणं न दोषं न क्रियाबलम् उदासीनः परावरदृगीश्वरः श्रीशुवाच इत्युदीर्घ्य कलो जीवः ज्ञातयस्तस्य देश तदा विस्मितम् उच्चस्वगमचित्वः आत्मस्नेहशृङ्खलां निहृत्य ज्ञातिको ज्ञातिर्देहं कृत्वोचिता क्रियः तत्यजुर्दुष्टजं स्नेहं सोहमोह भयातिदं बालज्ञो पीडितस्तत्र बालहत्याहतप्रभाः बालहत्याव्रतं चरुर्ब्राह्मणिनिरूपितं यमुनायम महाराज स्मरत्योत्विजभाषितं स इत्थं प्रतिबुद्धात्मा चित्रकेतत्प्रजोक्तिभिः गृहान्तकोपान् निष्क्रान्तः सर्वभङ्गाधिपत्वजः कालिन्त्यां विधिवत् स्नात्वा
कृतपुण्य छलाक्रियः मौनः संयत प्राणो ब्रह्मपुत्रो अवन्तत आय तस्मै प्रपन्नाय भक्ताय प्रयदात्मने भगवन्नारदप्रीदो विद्यामेताम् उवाचः ओम नमस्तभ्यं भगवते वासुदेवाय धीमहि प्रत्युम्नाय अनिरुद्धाय नमः संघर्षणाय च नमो विज्ञानमात्राय परमानन्तमूर्तये आत्मरामाय शान्ताय निवृत्तत्वैतदृष्टये आत्मानन्दानुभूत्यैव न्यस्तशक्त्योर्मये नमः ऋषिकेशाय नमः हते नमस्ते विश्वमूर्तये वयसुवरदे अप्राप्य वयस्युपरदे अप्राप्य य एको मनसा सह अनामरूपचिन्मतः स्वाभ्यान्नः सत्सत्परः यस्मिन्नितं यतश्चेदं तिष्ठत्यप्येति जायते मृण्मयेष्विव मृज्जादिस्तस्मै ते ब्रह्मणे नमः यन्न स्पृशन्ति न विदुर मनोबुद्धिन्त्रियासपः अन्तर्बहिश्च विदतमं व्योमवत्तन्नदो अस्म्यहं देहेन्द्रिय प्राणमनो धियो अमि यदां सवित्ता प्रचरन्ति कर्मसु नैवान् यदा लोहमिवाप्रदत्तं स्थानेषु तत् दष्टपदेशमेधि ओम नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपदिवे सकल सात्पद परिवृढ निखरकर कमल कुट्मल उपलालित चरणारविंद युगल परमेष्टि नमस्ते श्रीशुवाच भक्ता एदं प्रपन्नायः विद्यामादिश्य नारदः यया पंकरसा साकं दामः स्वयंभुवं प्रभो चित्रकेतुस्त विद्यां तम यदः नारद भाषितां धारयामास शब्दाहम् अभक्षः सुसमाहितः अतश्च सप्तरात्रान्ते विद्ययः ताद्यमानया विद्याधराधिपत्यं च स लेभिः अप्रतिहतं तपः ततः कतिपयाहोभिर्विद्यये तमनोगतिः जहामदेव देवस्य शेषस्य शरणान्तिकं प्रणालकौरं श्रीनिवासं स्फुरत् किरीटकेयूरकडितकङ्गणं प्रसन्नभक्तारुणलोचनं प्रथम तदर्श सिद्धेश्वरमण्डले प्रभुं तत्तर्शनत्वस्तसमस्तकिल्बिषः सच्चामलान्तकरणो शरणोऽप्ययान् मुनिः प्रबुद्धभक्त्या प्रणयाशुलोचनः प्रहृष्ट रोमाणमदादिपूरुषं स उत्तमश्लोक पदाब्जविष्टरम प्रेमाशुलेशिर् उपमेहयन्मुहुः प्रेम उपरुत्त अखिल वर्णनिर्गमहो नैवाशकत्तं कसिमीडितं चिरं ततः समाधाय मनोमनीषयः पपाशयेदत् प्रतिलप्तभागसौ निजं य सर्वेन्द्रियबाह्यवर्तनं जगत्कुलं सात्वतश्चास्त्रविग्रहं चतुर्गतवाच अजितजितः सममदिभिः साधिभिर्भवान् जितात्मभिर्भवता उजितास्ते अभि च भजताम् अहमात्मनां य आत्मदो अधिकरणः तपविपव खलु भगवन् जगत् उदयस्थितिलयादीनि विश्वसृजंस्ते हंसांस तत्र मशां स्पतन्ते पृथक् अभिमत्यां परमाणु महोदस्त्वम् आत्यन्तरान्तरवर्ति त्रयवितर परमाणु परम महोदस्त्वम् आत्यन्तरावर्ति त्रयविदुरः आदावन्ते अपि च सात्वाणं यत् ध्रुवं तदेव अन्तराले अपि शीत्यादिभिर्येष विगलाव्रतः शब्दभिर्दशगुणोत्तरस्तु गुणोत्तरैराण्डकोशः यत्र पदत्यनुकल्प स अण्डकोटिकोटिभिः तत् अनन्तः विषयतृशो नरपशवः य उवासदे विपूतिर्न परं त्वां देशमाशिष ईशः तत्र विनश्यन्ति यथा राजकुलं कामदीयस्तये रचितः न परमः रोहन्ति यथा कारम्बबीजानि ज्ञानात्मन्य गुणमये गुणगणो अस्य द्वन्द्वजालानि जिदमजिद तथा भवतः यदा आह भागवतन्तर्वमाणवत्यं निष्किञ्चन ये मणयः आत्मरामः यमुवासदे अपवर्गाय विषममदिर्न देत्रः नृणाम त्वमहमिति मम बदवेदिच्च यतन्यत्र विषमधिया सचितः यः स आविशतः शयिष्णुर् आदरमबहुलः क सक्षेमः निजपरयोः क्रियाणर्थ स्वपरद्रोहा धर्मेण स्वद्रोहात् दवः कोवः परसमीडया च तथा धर्मः न व्यभिचरति तवेक्षः ययाश विहितो भागवतो धर्मः स्तरसरसत्त्वकदम्बेषु अप्रदक् दियो यमुवासदे त्वाद्याः न हि भगवन् अघटितमिदं त्वत्तर्षणान् नृणाम् अखिलपापक्षयः यन्नाम सकृत श्रवणात् पुल्कसुख अभिविमुच्यते संसारात्
अद भगवन् वयम् अधुनः तत् अवलोक परिमृष्टा संयमला सुर ऋषिणः यत्वदितं तावकेन कथमन्यत भवति विदितमनन्त समस्तम तव जगदात्मनः जनिरिह आचरितम् वैज्ञाप्यं परमकुरः कियतिभः सवितुं रिव कत्योतिः नमस्तुभ्यं भगवते सकल जगत्स्थितिलयोतयेशाय जरवसित आत्मगतिः कुयोगिनम वितः परमहंसाय यमे स्वसन्तं अनु यम चेकिदानं भूमन् षष्ठभाग्यते यस्य मूर्तिः तस्मै नमो भगवते अस्तु सहस्रमूर्तने शिशुवाच संस्कृतः भगवान् एवम् अनन्तस्तम् अपाशद विद्याधरपदिं प्रीतिश चित्रकेतम कुरुत्वः श्रीभगवानुवाच यन्नारदाङ्गिरोप्यां देव्या हृदम मे अनुशासनम संसितासि तयाराचन विद्यया दर्शनाश्च मे अहं वहि सर्वभूतानि बोधात्मा बोधभावनः शब्दब्रह्म परं ब्रह्म ममोपे शाश्वतीन्द्रनु लोके विदतम् आत्मानं लोकं चात्मनि सन्ततम् उभयं च मया व्याप्तं मयः चैवोभयं कृतं यदा सशक्तपुरुषः विश्वं पश्यति चात्मनि आत्मानं एकदेशस्थं मन्यते स्वप्न उत्थितः एवं जागरणादीनि जीवस्थानानि चात्मनः माया मात्राणि विज्ञाः तद्द्रष्टारं परं स्मरेत् येन प्रसुप्तपुरुषस्वापं वेदात्मनस्तदा सुखं च निर्गुणं ब्रह्म तमात्मानम् अवेहि माम् उभयं स्मरद पुंसः प्रस्वाप प्रतिबोधयोः अन्वेदिः व्यतिरिच्येद तज्ज्ञानं ब्रह्म तत्त्व परम यदे तत् विस्मृतं पुंसो मद्भावं भिन्नमात्मनः तदा संसार यदस्य देहादेहो मृतिर्मृतिः तत्त्वेह मानुषं योनिं ज्ञानविज्ञानसम्भवाम् आत्मानं यो न बुद्ध्यतः न क्वचित् चमम् आप्नुयात् स्मृत्वेहायां परिक्लेशम् ततः फलविपर्ययम् अवयम् चाप्यनिहायम् सङ्कल्पात् विरमेत् कविः सुखाय दुःखमोक्षाय कुर्वादे तम्बदि करिः ततः अनिवृत्तिर अप्राप्तिर दुःखस्य च सुखस्य च एवं विपर्ययम् उत्पन्नानां विज्ञाभिमानिनाम् आत्मनश्च कदिं सूक्ष्मस्थानत्रय विलक्षणम् दृष्टसुधाभिर्मात्राभिर्निर्मुक्तः स्वेन तेजसा ज्ञानविज्ञान सन्तुष्टो मद्भक्तः पुरुषो भवेत् यदा वनेव मणिजिरे योगनैपुणबुद्धिभिः स्वार्थः सर्वात्मनाज्ञेयः यत् परात्मैकदर्शनम् तमेदशत्तया राजन् अप्रमत्तो वचो मम ज्ञानविज्ञानसम्पन्नो धारयन्नाशसित्यसि श्रीशुवाच आस्वास्य भगवान् नित्यं चित्रकेतुं जगद्गुरुः पश्यतस्तस्य विश्वात्मः ततश्चान्तर्तते हरिः श्रीहरे नमः शर्म शर्म गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ सप्तदशोऽध्यायः श्रीशुवाच यतश्चान्तर्हितः आनन्दस्तस्यै कृत्वा दिशो नमः विद्याधर चित्रकेतुश्चचारः गगनेश्वरः स लक्षणवर्षलक्षणाम् अव्याहत बलेन्द्रियः स्तूयमानो महायोगी मणिभिः चित्तचारणैः कुलाचलेन्द्रद्रोणीषु नानासङ्कल्पसिद्धिषु रेमः विद्याधरस्त्रीभिर्गावयन् हरिमीश्वरम् एकदा स विमानिनः विष्णुदत्तेन पास्पदः गिरिशं तदृशे गच्छन् परिदम चित्तचारणैः आलिङ्ग्याङ्गीकृतां देवीं बाहुना मुनिसंसदि उवाच देव्या शृण्वत्यः जहासोच्चैस्तदा तदन्तिके चित्रकेतुर्वाच एष लोकगुरुः साक्षात् धर्मं वक्ता शरीरनाम आस्ते मुख्य सभायमहि मिथुनी पूजा वाचया जडाधरस्तीव्रतवः ब्रह्मवादी सभापतिः अंगीकृत्य स्त्रियं चास्ते गदगृहे प्राकृतो यथा प्रायशः प्राकृतश्चाभिस्त्रियं रहसि बिभ्रति अयं महाव्रतधरः बिभर्ति सदसि स्त्रियं श्रीशुवाच भगवानपि तच्छ्रुत्वा प्रहस्यागादीर्नृप दृष्टिबभुव सदसि सत्याश्च तदनुव्रताः इत्यतत्वीर्यविदुषि ब्रुवाणि वसोवनम् ऋषाः देवी दृष्टायः निर्जितात्मा पार्वतीवाच अयं किमदनालोके शास्ता दण्डधर प्रभुः अस्मद्पितानां दुष्टानां निर्लज्जानां च विप्रकृते न वेद धर्मं कलह पद्मयोनिर्न ब्रह्मपुत्र मृगनारदात्यः न वै कुमारः कपिलो मनुश्च येनो निषेधन्त्य अधिवर्तिनं हरम् येषम् अनुत्यय पदब्च युग्मं जगद्गुरुं मङ्गलमङ्गलं स्वयं यशत्रबन्ध परिभूय सूर्यन् प्रशास्ति दृष्टस्तदयं हि तन्त्यः नायमर्हति वैकुण्ठ पदामूलो
नायमर्हति वैकुण्ठ पादमूलोपसर्पणम संभावितमतिः स्तप्तः साधुभिः पर्युपासितम अदपापीयसिं योनिम आसुरिम यो याहि दुर्मदे यदेह भूयो महतं न कर्ता पुत्रकिल्बिषम यदेह भूयो महतं न कर्ता पुत्रकिल्बिषम शिशुवाच एवं सप्तचित्रकेतुर् विमानात् अवरुह्य सह प्रसादयामास सतीं मूर्तः नम्रेण भारत चित्रकेतुर्वाच प्रतिकृष्णामि दे शापम् आत्मना अंजलिनाम्बिके देवैर्मध्याय यत्प्रोक्तं पूर्वदिष्टं हि तस्य तत् संसारचक्रे एतस्मिन् जन्तुर् अज्ञानमोहितः ब्राह्म्यन् सुखं च दुःखं च भुङ्क्ते सर्वत्र सर्वत्र नैवात्मनः परश्चापि कर्ता स्यात् सुखदुःखयोः कर्तारम् अन्यदे अप्राज्ञ आत्मानं परमेव च गुणप्रवाहः एतस्मिन् कशापः कोन्मनुग्रहः कस्वर्गो नरकः को वः किं सुखं दुःखम् एव वा एक सृजति भूतानिः भगवान् आत्ममायः येषां बन्धं च मोक्षं च सुखं दुःखं च निष्फलः न तस्य कश्चित् दैर्यः प्रदीपो न ज्ञातिर्बन्धुर्न परो न च स्वः समस्य सर्वत्र निरञ्जनस्य सुखो न राग कुतयेव रोषः तदापि तत्शक्तिं विसर्ग येषां सुखाय दुःखाय हिताय बन्धाय मोक्षाय च मृत्युजन्मनः शरीरिणां संशोधये अपकल्पते अधप्रसादये न त्वां शापमोक्षाय भामिनिः जन्मन्यस्य असादुक्तं मम तत्क्षम्यताम् मम तत्तु क्षम्यतां सति शिशुवाच इति प्रसाद्य गिरिशौ चित्रकेतुरत्यन्तमः जगामस्व विमानः पश्यतो स्मयं दोस्तयोः ततस्तु भगवान् रुद्राणीम् इदम् अब्रवीत् देवर्षितैत्यसित्तानां पार्षदानां च शृण्वताम् श्रीरुद्रोवाच दृष्टवत्यसि सुश्रोणिः हरिरद्भुतकर्मणः माहात्म्यं भृत्याणां निःस्पृहाणां महात्मनाम नारायण परा सर्वेन्न कुतश्चन बिभ्यति स्वर्ग अभवर्क नरकेषु अभिः तुल्यार्थदर्शिनः देहिनां देहसंयोगात् त्वन्त्वान्यस्मरलीलया सुखं दुःखं मृतिर्जन्मः शापानुग्रहे एव च अविवेककृतस्पुंस ह्यर्थवेद इवात्मनि गुणदोष विकल्पश्च विदेव सजीवत्कृतः वासुदेवे भगवते भक्तिमुत्पहतां नृणां ज्ञानवैराग्यवीराणां नेह कश्चित् व्यभाषयः नाहं विरिञ्चन कुमार नारदो न ब्रह्मपुत्र मणिः सुसुरेशः पितामह यस्य हितं हंसकांसका न तत्स्वरूपं प्रतिकीर्षमाणः न ह्यस्यास्ति प्रिय कश्चन न प्रियः स्वपरो अभिवा आत्मत्वात् सर्वभूतप्रियो हि हरिः तस्य चायं महाभागचित्रकेतुः प्रियो बालकः सर्वत्र समदृक् ह्यहं चैवाच्युतप्रियः तस्मन्न विस्मयः कार्यः पुरुषेषु महात्मसु महापुरुष भक्तेषु शान्तेषु समदर्शिषु शिशुवाच इति श्रुत्वा भगवतः शिवस्य उमा अभिभाषितं बभूव शान्तति राजने देवीः विगतविस्मया इति भागवतो देव्यः प्रतिसप्तम् अनन्तमः मत्ना सञ्चक्रुहे शापं एतावत् साधुलक्षणं यज्ञे त्वष्टुर्दक्षिणाग्नौ दानिविं जग्ने दक्षिणाग्नौ दानिवेम योनिमाश्रितः वृत्रः इत्यभिविख्यातो ज्ञानविज्ञानसंयुतः एतत् सर्वमाख्यातं यन्मां त्वं परिपृच्छसि वृत्रस्य असुरजातिश्च कारणं भगवन्मदेः इतिहासमिमं पुण्यं चित्रकेतुर्महात्मनः माहात्म्यं विष्णुभक्तानां सत्त्वः बन्धात् विमुच्यते एतत् प्रादुरुत्थाय सत्त्वया वाक्यतः पठेत् इतिहासं हरिं स्मृत्वा स याति परमं गतिम् श्रीमद्बाहुति महापुराणे परमसंहितायां षष्ठस्कन्ध चित्रकेतुशापो नाम सप्तदशाध्यायः श्री हरि नमः शरणं नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द जय जनिकान्तस्मरण जय जय राम रामांजनेय स्वामी की जय। अथ अष्टादशाध्यायः श्रीशुकोवाच कृष्णस्तपत्नि सवितुः सावित्रीं जाहृतिं तयिम अग्निहोत्रं पशुं सोमं चातुर्मास्य महामहान् शत्रुभगस्य भाज्यङ्कः महिमानं विभुं प्रभुम् आशिषं च वरारोहं कन्यां प्रासयति सुव्रतं ताधो कुः शनिवारे राघाचानुमतिस्तदा रासायं दर्शमद प्राप्त प्रातः पूर्णमासम् अनुक्रमात् अग्निं पुरुष्यान् आदत्त क्रियायाम समनन्तरः वर्षणि चर्षणि वर्णस्य आसीत् यस्यां जातः भृगुः पुनः वाल्मीकिश्च महायोगी वाल्मीकिः तपवत्कृः अगस्त्यश्च वसिष्ठश्च मित्रवर्णयो ऋषि रेदशिशि चतुः कुम्भिः वस्यः सन्निधौ तृतम् रेवत्यमित्र उत्सर्गम् अरिष्टम् पिप्पलम् व्यदत् पैलोम्यामिन्द्र आदत्त तेन पुत्रान् इति न श्रुतम् जयन्तं ऋषभं ततः तदीयं मेष्टोषं प्रभुः उरुक्रमस्य देवस्य माया वामनरूपिणः कौर्मो
कीर्तौ पत्न्यं बृहत्श्लोक तस्यासन् सौभगादयः तत्कर्म गुण विद्याणि काश्यपस्य महात्मनः पश्चात् वक्ष्यामहे आदित्यं यतः भाव तदारभ अद कश्यपदायातान् तैतेयान् कीर्तयामि दे यत्र बाहवद श्रीमन्प्रह्लादः बलिरेवचः तिरेत्वावेव तायदः तैत्यदानव वन्तितौ हिरण्यकशिपुर्नामः हिरण्याक्षस्य कीर्तितः हिरण्यकशिपुर्भार्यां कयादुर्नाम दानवी जम्बस्य तनया दत्तः सुषिभे चतुरसुदान् सह्रादं प्राकाणुह्रादं ह्रादं प्रह्लादमेव च तत्स्वसा सिंहिका नामे राघव विप्रचितो अकृहित शिरो आहरत् यस्य हरिचक्रेण विपदो अमृतम् संह्रादस्य हृदिर्भार्यासूद पंचजनम संह्रादस्य हृदिर्भार्यासूद पंचजनम ततः ह्रादस्य तमनिर्भार्यासूद वादाभिमिल्बलम् यो अगस्त्याय तदिदये पेचे वादाभिमिल्बलः अणुह्रादस्य विसर्ज्ञायां बाष्कलो महिषस्तदा विरोचनस्तु प्राह्लादिर्देव्यस्तस्य अपवत्तु बलिः बाणज्येष्ठं पुत्र सदम् अशनायां ततो अपवत् दास्यानुभाव सुश्लोक्यः पश्चादेवापि दास्यते बाण आरात्य गिरिशं लेभे तद्गण मुख्यतां तस्पार्श्वे भगवन्नास्ते ह्यत्यापि पुरबालकः मरुतस्थः तिदे पुत्र चत्वारिंशन्नवादिकाः आसन् अप्रजः सर्वे नीतः इन्द्रेण सात्पदां राजवाच कथं च आसरं भावम् अवोक्योत्पत्तिकं गुरोः यन्त्रेण प्रापितः सात्म्यं किं तत्साधु कृतं हृदैः इमे सत्तदे ब्रह्मन् ऋषयो हि मया सह परिज्ञानाय भगवंस्तन्नः व्याख्यातुमर्हसि सुदुवाच तत्विष्णुरातस्य स बादरायनिर्वचः निसंज्ञातृतम् अल्पम् अर्थवत् सभाजयन् सन्निवृतेन चेतसा जहाद सत्रायन सर्वदर्शनः श्रीशुवाच हरपुत्रातिथिः सक्रभाष्णी ग्राहेण विष्णुना मन्युना शोकदीप्तेन ज्वलन्ति पर्यचिन्तयत् कदा नः प्रातःहन्तारम् इन्द्रियाराममुल्पणम् अक्लिन्न हृदयं पापं घातयित्वा सये सुगम प्रेमवित्तभस्मसंज्ञा आसीत् यस्येषा अभिहितस्य च बोधदृक् तत्कृते किं वेदः नर्यो यतः आशासानस्य तस्येदम ध्रुवमुन्नत चेतसः मदशोषक इन्द्रस्य भोगात्येन सुतो हिमे यदि भावेन स भर्तुराचचारासकृत्प्रियम् शुश्रूषया अनुरागेण प्रश्रकेन तमेन च भक्त्या परमया राजन् मनोचर्वल्गुपाशितिः मनोजक्राः भावक्त्या सुस्मिताभाङ्गवीक्षणैः एव स्त्रिया झडि बोधः विद्वानपि विदग्धया बाणमित्याह विवशः न तच्चित्रम हि योषिति विलक्यैकान्त बोधान हि बोधान्ता यादो बोधान यादो प्रजापतिः स्त्रियं चक्रे स्वदे हत्तं यया पुंसां मदिर्हृदा एवं शुश्रूषितस्ताद भगवान् कश्यपस्त्रिया रहस्य परमप्रीतो तिदिमाः अभिनन्त्य च हसिवोच वरं वरय वामरो प्रीतस्ते अहमरिन्तमे अहम् अनिन्तिदे सुया भक्तरि सुप्रीते कामः इह चाकमः पदिरेव हि नारायणं दैवतम परमं स्वदम मानसः सर्वभूतानां वासुदेवः श्रियपदिः स एव देवता लिङ्गे नामरूप विकल्पितः युज्यते भगवान् पुंभिः स्त्रीभिश्च पदिरूपदृक् तस्मात् पतिव्रतानादिः श्रेयस्कामः सुमत्यमहे यजन्ते अनन्यभावेन पतिमात्मानम् ऐश्वरम् सोऽहं त्वया अर्चिता वत्रैः एतृग्भावेन भक्तितः तत्ते सम्पादये कामम् असदीनां सुदुर्लभम् यदुर्वाच वरदौ यदि मे ब्रह्मन् पुत्रमिन्द्रहणं प्रणहे अमृत्यमृतपुत्राहं येन मेः कादितौ सुदौ यशम्यथा त्वचः विप्रः विमनाः पर्यदप्यतः अहो अधर्मः सुमहान् अत्यात्मे समुपस्थितः अहो अत्यन्द्रियारामो योषमय्यः मायः गृहीत चेदः कृपणः पदेश्यः नरके ध्रुवम् को अधिक्रमो अनुवर्तन्त्यां स्वभावमिह योषितः दिङ्मम बदाबुदं स्वार्थः यदहं त्वजितेन्द्रियः
शरत्पद्मोत्सवं वक्रम वक्रम वजश्चः श्रवणामृतम हृदयं सुरतारापम स्त्रीणां कोपेत चेष्टितम न हि कश्चित् प्रियः स्त्रीणाम् अंजसा स्वाशिषात्मनां पदिं पुत्रं प्रातरं वहाक्नन्त्यर्थे गादयन्ति च प्रदिशदं तदा मितिः वचस्तन्न वृषा भवेत् पदम नार्हति चेन्द्राभिः तत्रेदम् उपकल्पदे यदि संजन्ते भगवान् मारुतिः कुरुनन्तरः उवाच किञ्चित् कुपितः आत्मानं च विगर्हयन् हर्षिवाच पुत्रस्ते भविता भत्रे इन्द्रः देववान्तवः संवत्सरं ऋतमिदम यत्यञ्चो दारयिष्यसि दिद्रुवाच दारयिष्य व्रतं ब्रह्मन् ब्रूहि कार्याणि यानि मे यानि च निषिद्धानि न व्रतमक्नन्ति यानि तु वशिवाच न हिंस्यात् भूतजातानि न सभेन्नान्तृतं वदेत् न चिन्त्यान् न करोमणि न स्पृशत्यत् अमङ्गलम् नाप्सस्नायन्न कुप्यतः न संभाषेत दुर्जनैः न वसिता दौदवास सृजं च विवृततम क्वचित् नोचिष्टं चण्डिकान्नं च सामेशं वृषलाहृतं बुञ्चिदोदक्यया दृष्टं पिबेत अञ्जलिना तपः नोचिष्टा स्पृष्ट सरलः सन्त्यायम मुक्तमुत्तचः अनच्चिता संविद वाङ्नासंविदा बहिश्चरत् नादौद पादप्रयदा नात्रवान्नो उदक्षिराः सैदनापराङ्नान्ये न नग्न न च सन्त्ययोः तौदवासा सुजय नित्यं सर्वमङ्गलसंविदः भोजयत् प्रातरासात् प्रागो विप्रान् श्रियम् अच्युतं स्त्रियो वीरवधिश्चाच्यत् सगन्ध बलिमण्डलेः पदिं चाच्योपदिष्टेद ध्यायत् कोष्ठकदमच्छतं सांवत्सरं पुंसवनं व्रतमेदत् अविप्लुतं धारयिष्यसि चेतुप्यं चक्रः भविता सुधः बाणमिति अभिप्रेत्याद तिथिराजन महामणः काश्यपं गर्भमादत्त व्रतं चाञ्चो तदारसा मातृश्वासुरभिप्रायमिन्द्र आज्ञायमानद शुश्रूषणेन आश्रमस्तां तिथिं पर्यचरत् कविः नित्यं वनात् समर्थः फलमूल समित कुशान् पत्रांगुरं मृदो अवस्थ काले उपाहरत् एवं दस्य व्रतस्थाय व्रतचित्रं हरीन्द्रभः प्रेप्सु पर्यचरत् जिह्मो मृगहेव मृगाकृतिः नात्यगच्छत् व्रतचित्रं तत्पुरादः महीपदे चिन्तां तीव्रं गतः शक्रतेन मेह स्याच्छिवं त्वः एकदा साधु सन्ध्यायाम् उच्छिष्ट व्रतकर्षिता अस्पृष्टभार्य दौदाङ्गृहे स्वश्वापः विधिमोहितः दत्तः तदनन्तरं शक्रो नेत्रापहृतचेतसः तिथिः प्रविष्टवतरम योगेशो योगमायः सकर्त शब्दता कर्पम वज्रेण खणकप्रभम रुदन्तं शब्ददैकैकं मा रोदिरिति तान् पुनः ते तमुचो पाद्यमानः सर्वे प्राञ्चलिको नृपः नो जिगांससि किमिन्त्र प्रातुरो मर्दस्तव मा वैष्टभ्रातुरो मह्यं योऽयमित्याह कौशिकः अनन्य भावन पार्षदान् आत्मनो वरदां गणान् न ममार तिथिर्कपः श्रीनिवासानुकम्पया बहुधा कुलिचक्षुन्नो द्रोण्यस्त्रेण यदा भवान् सखदृष्ट्वा आदिपुरुषं पुरुषो यादि साम्यतां संवत्सरं किञ्चिदोणं दित्यां यत् हरिरर्चितः सजुरिन्द्रेण 50 देवास्ते मरुदा अभवन् व्यपोक्ष्य मातृदोषमध्ये हरिणा सोमवा कृतः यदिरुत्थाय तत्रषे कुमारान् अनरप्रभान् इन्द्रेण सहितान् देवीः पर्यदुष्यत्तनिन्तिता अद्यन्त्रमाह तादाहम् आदित्यानम् भयावहम् अपत्यमिच्छन्त्याचरम् यदमेदत् सुदुष्करम् एकसङ्कल्पित पुत्र शब्दापमन् कथम यदि देहे विदितम पुत्र सत्यं कथय मां वृषा इन्द्रवाच अम्बदे अहं व्यवसितम् उपदार्यागतो अन्तिकं लप्तान्तरो अचितं गर्भम् अर्थपुत्रिर्न धर्मवित् हृदय में शब्दता गर्भः आसन शब्द कुमारकः दे अभि
चैघैकसो वृक्ष्ण शब्ददानाभिमम्रिरे ततस्तत्र परमाश्चर्यं वीक्ष्य अद्यावसितं मया महापुरुषम् ऊजायः सिस्तिः काप्यानुषङ्गिनी आराधनं भगवती क्षमाणा निराशः येदहो नेच्छन्त्यपि परं तेः स्वार्थकुशला स्मृताः आराध्यात्मप्रदं देवं स्वात्मानं जगदीश्वरं को प्रणीते गुणस्पर्शम बुधः स्यान्नरके अभियत् तदिदं मम दौर्जन्यं बालिशस्य महीयसी शान्तमर्कस्य मादस्त्वं दृष्ट्यः गर्भो मृदोत्थितः शिशुवाच इन्द्रस्तयाप्यनुज्ञातः स्वत्वभावेन तुष्टयः मरुद्भिः सकलं नत्वः जगाम त्रिदिवं प्रभुः एवं ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि मङ्गलं मरुतं जन्म किं भूयः कथयामि ते श्रीहरि नमः शरणं नमः गोपिकार्जुनस्मरणं गोविन्द गोविन्द अदये गुणविंशत्ययः राजोवाच वृतं पुंसवनं ब्रह्मन् भवदा यत्पुदीरितं तस्य वेदम् इच्छामि येन विष्णुः प्रसीदति श्रीशुकोवाच शुक्ले मार्गशिरे पक्षे योषिद्भत्तुरनुज्ञया आरवेदकृतमिदं सर्वकामिकमादितः निशम्यमर्तां जन्मः ब्राह्मणान् अनुमन्त्र्य च स्नात्वा शुक्लदधि शुक्ले वसिता अलङ्कृत अम्बरे भोजयत् प्रादलासात् प्राक् भगवन्तं श्रिया सह अलं ते निरपेक्षायः पूर्णकाम नमोऽस्तुते महाविभूतिपदये नमः सकलसिद्धये नमः सकलसिद्धये यदा त्वं कृपया भूत्या तेजसः महिनौजसा जष्टं येष गुणैः सर्वस्ततो असि भगवान् प्रभुः विष्णुपत्नी महामाये महापुरुषलक्षणे प्रियेदा मे महाभागो लोकमातर नमोऽस्तुते ओम नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपदये सह महाविभूतिभिर् बलिम् उपहरणानेदि अनेनाहर मंत्रेण विष्णुरावाहन अर्घ्यवात्यो उपस्पर्शनस्नान वासो उपवीते विभूषणं गन्धं पुष्पधूप दीपोपहार आद्यो उपचारांश्च समाहित उपाहरेत् अविशेषं तु जुहुयात् अनले द्वादशाहुतिः। ओम नमो भगवते महापुरुषाय महाविभूतिपदये स्वाहेति श्रियं विष्णुं च वरदो आशिषाम प्रभवा उपौ भक्त्या संभोज्य नित्यं यदिच्छेन्ते सर्वसम्पतः प्रणमेत् दण्डवत् भूमौ भक्तिप्रक्वेण चेतसा दशवारं जपेन्मात्रं ततस्तोत्रम् उदीरयेत् इवां तु विश्वस्य विभु जगत्कारणं परम इयं प्रकृति सूक्ष्मः मायाशक्तिर्दुरत्यया तस्य अधीश्वरः साक्षात् त्वं एव पुरुषपरः त्वं सर्वयज्ञ ज्ञेयं क्रियेयं बलभुक् भगवान् गुणव्यक्तिरियं देवी व्यञ्चको गुणभुक् भवान् त्वं हि सर्वशरीरात्मा श्रीः शरीरेन्द्रिय आशया नामरूपे भगवतिः प्रत्ययस्त्वम् अपाश्रयः यदा युवां त्रिलोकस्य वरदौ परमेष्ठिनः तदा उत्तमश्लोक सन्तु सत्य महाशिषः इत्यभिष्टोय वरदम श्रीनिवासं श्रियासः तन्निस्सार्योपहरणं तद्वा आचमनम् अर्चयेत् ततस्तुवेद स्तोत्रेण भक्तिप्रक्वेण चेतसा यज्ञोच्छिष्टमवक्राय पुनरप्यार्चयेत् हरिं पदिं च परया भक्त्या महापुरुष चेतसा प्रियस्तैरुपनमेत् प्रेमशील स्वयं पदिः विप्रियात् सर्वकर्माणि पत्न्या उच्चावचानि च कृतमेकतरेणापि तं वत्युरुभयोरपि पद्यं कुर्यात् अनर्थायं पदिरेतत् समाहितः विष्णुपदमिदं बिभृन्न विहन्यात् कथञ्चन विप्रंस्तुयो वीरवदि षड्गन्धं बलिमण्डनैः अर्चत् हरहर भक्त्या देवं नियममास्थितः उत्वास्य देवं स्वे तन्निवेदितुम् अकृतः आद्यदात्मा विशुद्ध्यर्थम सर्वकामार्थये तथा एतेन पूजा विधिनः मासानत्वादश हायनं नेत्वादो उपचरेत् सात्वी कार्तिके चरमे अहनि स्वबुधे उपस्पृश्य कृष्णमप्यर्च्य पूर्ववत् पयश्रुदेन जिह्यान् चरणः सर्पिषा पाहयक्ते विधानेन द्वादशैवाहुतिपदिः आशिषशरस आदाय
तुझहि प्रीतिः समीरितः प्रणम्य सरसा भक्त्या पुञ्चेत ततनुज्ञया आचार्यमकृतः कृत्वा वाक्यद सकपन्तभिः तत्यात् पत्नी चरो शेषम सुप्रजस्तम सुसौभगम सुसौभगम ऐसा चरित्वा विधिवत् प्रथम विभोर अभिप्सितार्थम लभते पुमाणिह अभिप्सितार्थम लभते पुमाणिह स्त्री त्वेदत् आस्तायं लभेत सौभगम स्वयं प्रजां जीव पतिम यशो गृहम अन्य च विन्तेद समग्र लक्षणम भरन्तो वीरा आदिकिल्पिषा कदिम मुद प्रजा जीव सुधा धनेश्वरी सुदुर्भगा सुभगा रूपम अकर्यम विन्तेत विरूपः विरजः विमुच्यते य आमया हम एतत् पठन् अप्यदीये च कर्मणि अनंत तृप्तिः पितृदेवतानां एतत् पठन् अप्यदीये च कर्मणि अनंत तृप्तिः कर्मण्यनंत एतत् पठन् अप्यदीये च कर्मण्यनंत तृप्तिः पितृदेवतानां दृष्टा प्रयच्छन्ते समस्त कामान् होमावसाने हुदबुक श्रीहरिश्च राजन महन्म दृष्टा प्रयच्छन्ते समस्त कामान् एतत् पठन् अप्यदीये च कर्मण्यनंत तृप्तिः पितृदेवतानां दृष्टा प्रयच्छन्ते समस्त कामान् होमावसाने हुदबुक श्रीहरिश्च राजन महन्मरुतं जन्म पुण्यम तिथिर्व्रतम चाभिहितं महत्ते इति श्रीमद्भागवते महापुराणे वैयासिकम् अष्टादशसहस्र्यां पारमहंस्यां संहितायां षष्ठस्कन्धे पुंसवनव्रतकथनं नाम एकोनविंशोऽध्यायः इति षष्ठस्कन्धः समाप्तः। इति श्रीमद्भागवते महापुराणे वैयासिकम् अष्टादशसहस्र्यां पारमहंस्यां संहितायां षष्ठस्कन्धे पुंसवनव्रतकथनं नाम एकोनविंशोऽध्यायः इति षष्ठस्कन्धः समाप्तः। हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत्। श्री हरे नमः शरणे नमः गोपिका जीवनस्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय சிதாபதே ராம ராம இதோட ஆறாம் ஸ்கந்தம் பூர்த்தி அடைஞ்சிச்சு. அதாவது ஏழாம் ஸ்கந்தம் பிரவேசிக்கணும். ராம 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 சிதாபதே ராம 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 ராம் ராம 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 ராம் ராம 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 ராம் ராம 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 ராம் राम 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 श्री राम सिंह की जय आंजनेय स्वामी की जय श्री हरि राम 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 राम